हरे कृष्णा माइक बरते स्टार्ट करछुना हरे कृष्णा हांग उपस्थित आशिल्ल्या सकट भक्त वृंदाक भगवत पुराण कोंकणी हांगेल तर्फेन हांव मनस्पूर्वक स्वागत करता आज ही अपरा एकादशी सो प्रति एकादशीक भगवत पुराण कोंकणी हांनी संपूर्ण भगवत गीता पारायणाचे आयोजन करता आसची सो तशींच आज ही संपूर्ण भगवत गीता पारायण आसा सो आम्ही आज ही गुरुले देवाले आणि मलगडे लुड कास्कोनु आयचे हे कार्यक्रम आम्ही शुरू करूया सुरवेक आम्ही मंगलाचरणम देखून आम्ही सुरू करताची सो आज मंगलाचरण सांगू येत असची ममताशणी माताजी हरे कृष्णा ममताशणी माताजी हरे कृष्णा माताजी। ओम अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरुवे नमः। श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपकदा मह्यं ददाति स्वपदान्तिकं वन्देऽहं श्रीगुरो श्रीयुतपदकमलं श्रीगुरून् वैष्णवांश्च श्रीरूपं साग्रजातं सहगणा रघुनाथान्वितं तं सजीवं साद्वैतं सावधूतं परिजनासहितं कृष्णचैतन्यदेवं श्रीराधा कृष्णपादान् सहगणा ललिता श्रीविशाखान्वितांश्च हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांत राधा कांता नमोस्तुते तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। नमो विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामिन् इति नामिने। नमस्ते सारस्वती देवी गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे। जय श्री कृष्ण चैतन्य प्रभु नित्यानंदा श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंदा। जय श्री कृष्ण चैतन्य प्रभु नित्यानंदा श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंदा। हरे कृष्णा कृष्ण कृष्णा हरे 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 राम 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 हरे हरे। हरे कृष्णा कृष्ण कृष्णा हरे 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 राम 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 हरे हरे। हरे कृष्णा। हरे कृष्णा मस्त मस्त धन्यवाद ममता माताजी तुम्ही मधुर सुरीली आवाजान आज मंगलाचरण शुरू केलें आयचे आमगेले भगवद्गीता पारायणाक स्टार्टिंग दिलें भारी छंद करून सो तुमकां मस्त मस्त धन्यवाद अशी तुम्ही मुखारी तुमगे सेवा येवन कंटिन्यू करता म्हणून हांव तुमगेले निमूत घेता सो आता गीता महात्म्य सांगू येता सची रामकृष्ण प्रभुजी हरे कृष्ण प्रभुजी हरे कृष्णा माताजी। नलिनम्मा ओम परमात्मने नमः। हरि ओम। अत गीता महात्म्य गीता शास्त्रमिदं पुण्यं यः पठेत् प्रयतः पुमान्
विष्णो पदमवाप्नोति भयशोकादिवर्जितः गीताध्ययनशीलस्य प्राणायामपरस्य च नैव सन्ति हि पापानि पूर्वजन्म कृतानि च मलनिर्मोचनं पूसां जलस्नानं दिने दिने चक्रकीताम्बसी स्नानं संसारमलनाशनम् गीता सुगीता कर्तव्या किमन्ये शास्त्रविस्तरै या स्वयं पद्मनाभस्य मुखपद्माद्विनिसृता भारताम्र सर्वस्वं विष्णोर्वक्राद्विनिसृतम् गीता गंगोदकं पीत्वा पुनर्जन्म न विद्यते सर्वोपनिषदो गावो दुग्धा गोपालनन्दनः पार्थो वत्स सुधीर्भोक्ता दुग्धं गीतामृतं महत् एकं शास्त्रं देवकी पुत्र गीत मेको देवो देवकी पुत्र एव एको मन्त्रस्तस्य नामानि यानि कर्मापेक्यं तस्य देवस्य सेवा हरि ओम हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्ण हरे कृष्णा नन्नम्म सगळ्याला दंडवत प्रणाम मस्त थँक्स हरे कृष्णा विद्यापीठ माताजी चान्स दिल्याक मस्त मस्त धन्यवाद हरे कृष्णा प्रभुजी मस्त मस्त धन्यवाद तुम्ही गीता पारायण मात भगवद्गीता हे पुरा जन तुमगे फॅमिली तांकां इन्वॉल्व करता सो मस्त खुश जाता मंगलाचरणामणी आमगेला गीता महात्म्य सो तुम्ही अशेंची पुरा जनाक तुमगे फुल फॅमिली गीता महात्म्य आणि मंगलाचरण एक पटी पुरा जना सांगून दियाची आमकी तुमगे स्टार्टिंग येता आमकी इजी जाता चलो प्रभु जिल्ह्याने ममता शनी माता जिल्ह्याने प्रभु जिल्ह्या रिलेटिव्ह असती पुरा जना येता सो मस्त मस्त धन्यवाद माताजी हरे कृष्णा सो आता मी भगवद्गीता पारायण मुखासूया राजना गाव वापस स्वागत करता या पारायणाक फर्स्ट चॅप्टर अर्जुन विषाद योग हे सांगू येतसची ममता शनी माताजी हागे टीमा हरे कृष्णा माताजी हरे कृष्णा फर्स्ट चॅप्टर अर्जुन विषाद योग सांगच्या येतसा भक्त कियान भक्त नमन आणि व्यंकटेश प्रभू आणि शैला माताजी श्लोक 1 to 11 आणि मारुती प्रभू आणि प्रीती माताजी श्लोक 12 to 19 राधिका माताजी आणि भक्त क्षितिज श्लोक 20 to 25 माया माताजी आणि पांडुरंग प्रभू श्लोक 26 to 32 आणि रूपा माताजी श्लोक 33 to 35 आणि भक्तीन चिरस्वी उमेश प्रभू उषा माताजी आणि श्रीनिती माताजी श्लोक 36 to 47 हरे कृष्णा कियान देवा स्टार्ट कर हरे कृष्णा ओम परमात्मने नमः अथ प्रथमोऽध्याय अर्जुन विषाद योगः धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः मामका पाण्डवाश्चैव किम अकुर्वत संजय उवाच दृष्ट्वा तु पाण्डवानीकं व्योधं दुर्योधनस्तदा आचार्यमुपसंगम्य राजा वचनमब्रवीत् हरे कृष्णा हरे कृष्णा पश्येतां पाण्डुपुत्राणाम् आचार्य महतीं च मूं व्यूढां द्रुपदपुत्रेण तव शिष्येण धीमता अत्र शूरा महेश्वासा भीमार्जुन समायुधि युयुधानो विराटश्च द्रुपदश्च महारथः
दृष्टकेतुश्चेकितानः काशीराजश्च वीर्यवान् पुरुजित् कुन्तिभोजश्च शैब्यश्च नरपुङ्गवः युधामन्युश्च विक्रान्त उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथः अस्माकं तु विशिष्टाये तान्तिबोधद्विजोत्तम नायका मम सैन्यस्य संज्ञातं तां ब्रवीमि ते भावान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सौमदित्तैव च। हरे कृष्ण। हरे कृष्ण। अन्ये च बहवः शूरः मदर्थे त्यक्तजीवितः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदः अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं त्विदमेतेषां बलं भीमाभिरक्षितम् अवनेषु च सर्वेषु यथा भागमवस्थितः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि। हरे कृष्ण। हरे कृष्ण। तस्य तज्जनयन् हर्षं कुरुवृद्धपितामहः सिंहनादं विनद्योचये शङ्खं ददमौ प्रतापवान् ततः शङ्काश्च भैर्यश्च पनवानकगोमुखाः सहसैवाभ्यहन्त्यन्त सशब्दश्च तुमुलोऽभवत्। हरे कृष्णा। ततः श्वेतैले युक्ते महती सञ्जने स्थितौ माधवः पाण्डवा चैव दिव्यौ शङ्कौ प्रदद्मतु पाञ्चजन्यं ऋषिकेशो देवदत्तं धनञ्जयः प्रौढं ददौ महाशङ्कम् भीमकर्मावृकोदरः अनंत विजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः सहदेवश्च सुघोषमणिपुष्पकौ काशश्च परमेश्वासः शिखण्डी च महारथः धृष्टद्युम्नो विराटश्च सात्यकिश्च अपराजितः द्रुपदो द्रौपदेयाश्च सर्वश पृथ्वीपते सौभद्रश्च महाभावो शङ्कादद्भुं पृथक् पृथक् सह घोषोधात्र राष्ट्राणां हृदयानि व्यधारय नभश्च पृथिवीं चैव तुमुलो व्यनुनादयन्। हरे कृष्ण। हरे कृष्ण। अत व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः प्रवर्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डवः ऋषिकेशं तदा वाक्यमिदमाह महीपते। अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापयाम्यच्युत यावदेतान्निरीक्षेऽहं योद्धुकामानवस्थितान् कर्मया सह योद्धव्यं मस्मिन् रणसमुद्यमे योत्समानो समागतः राष्ट्रस्य दुर्बुद्धे श्रवः।
हरे कृष्ण हरे कृष्ण। संजय उवाच एवमुक्तो ऋषिकेशो गुडाकेश न भवत सेनयोर्मध्ये भीष्मद्रो प्रपुत्रं निशां च महीक्षितान् पार्थ पश्येतान् समवेतान् पुरानिति। हरे कृष्ण। तत्र हरे कृष्ण। तत्र पश्यसि तान् पार्थ पितृनथ पितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखींस्तथा श्वशुरान् सहृदयश्चैव सेनयोर्भयोपरि तान् समीक्ष्य स कौन्तेयः सर्वान् बन्धून् व्यवस्थितान् कृपया परया विष्टो विषिदन्नि बभ्रमिवित्। अर्जुन उवाच दृष्टेमं स्वजनं कृष्ण युत्सं समुपस्थितं सीदन्ति मम गात्राणि मुखं च परिशुष्यति वेपथुष्यत् शरीरे मेरो महर्षश्च जायते। हरे कृष्ण। हरे कृष्ण। गाण्डीवं शंसते हस्तात् त्वक्चैव परिदह्यते न च शक्नोम्यवसत्स्थातुं भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयं पश्यामि हत्वा स्वजनमाहवे न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किं नो राज्येन गोविन्द किं भोगैर्जीवितेन वा येषामर्थे काङ्क्षितं नो राज्यं भोगा सुखानि च। हरे कृष्ण। हरे कृष्ण। येषामर्थकाङ्क्षितं नो राज्यं भोगाः सुखानि च त एमवस्थिता युद्धे प्राणांस्त्यक्त्वा धनानि च आचार्य पितरः पुत्राः तथैव च पितामहा मातुलाः श्वशुराः पौत्राः शालाः सम्बन्धिनस्तथा एतान् हन्तुमिच्छामि घ्नतोऽपि मधुसूदन अपि त्रैलोक्यराज्यस्य हेतोः किं नु महि कृते। हरे कृष्ण। हरे कृष्ण। निहत्याधार्तराष्ट्रान् कापीति जनार्दन पापमेश्वाश्रयितत्वान् तथैतानाततायिनः तस्मात् अहं वयं दूतं धार्तराष्ट्रान् सभा बान्धवान् त्रजनं हि कथं हत्वा सुखेन साम माधव। हरे कृष्ण। हरे कृष्ण। यद्यप्येते न पश्यन्ति लोभोपहत चेतसः कुलक्षयकृतं दोषं मित्रद्रोहे च पातकम् कथं न ज्ञेयम् अस्माभिः पापात्मानिवर्तित्वम् कुलक्षयकृतं दोषं प्रपश्यद्भिर्जनार्दन कुलक्षये प्रणश्यन्ति कुलधर्माः सनातनः धर्मनष्टे कुलं कृत्स्नम् अधमो अभिवत्सुता अधर्माभिभवात् कृष्णा प्रदश्यन्ति कुलस्त्रियः स्त्रीषु दृष्ट्वा सुवाष्णेय जायते वर्णसंकरः। हरे कृष्ण। हरे कृष्ण। संकरो नरकायैव कुलघ्नानां कुलस्य च
हरे कृष्णा वॉइस लो मॅम. ऐक ना तीन मुखार येऊन सांग शेनीती. कुलधर्माणां मनुष्याणां जनार्दन नरकीनियतं वासो भवतीत्यनुशुश्रमा. हरे कृष्णा. हरे कृष्ण. अहो अहो बत महत्पापं कर्तुं व्यवसीता वयं यद्राज्य सुखो लोभेन हन्तु स्वजनमुद्यताः. हरे कृष्णा. यदि मामुद्रिकारम् अशस्त्रं शस्त्रप्राणयः राष्ट्रं रनिहन्युः तन्मे क्षेमतरं भवेत्. संजय उवाच एवमुक्त्वा जनकाङ्के ततो बद्धोपविशत् विसृज्य सचरं चापं लोकसंविन्नमानसः. ॐ श्री तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुन योगो नाम प्रथमोऽध्यायः. हरे राम हरे राम राम हरे कृष्णा. चिरस्वी चंद संगलगुंडिन भक्त कियान, वेंकटेश प्रभु, शैला माताजी, मारुति प्रभु, प्रीति माताजी, राधिका माताजी, भक्त क्षितिज, माया माताजी, पांडुरंग प्रभु, रूपा माताजी, उमेश प्रभु, उषा माताजी, श्रीनीती माताजी आणि भक्तीन चिरस्वी आणि सुमती, भक्तीन सुमती सगळ्यां चंद कोण सांगलाय, भारी लाईक कोण सांगलाय. आणि बिगिन श्रीनीती माताजी मात्र चिके ऐकल ना, एक दोन श्लोक स्टार्टिंग बाग सगळे ऐकलंय. मस्त मस्त धन्यवाद. आणि ऐकल ना शिल्या का चूक मागत असं क्षम कर का म्हणून सांगून घेता विद्या माताजी. हरे कृष्णा. हरे कृष्णा. हरी बोल माताजी. तसं म्हणशी म्हण वापरगुद ना लास्ट म्हणचे शिला म्हणला हवं की तुम्ही पुरा टीम फुल्ल एक फॅमिली तो इतलं चंद तुम्ही इन्वॉल्व केला भगवत पारायणात भगवद्गीता पारायणात खुशी येता पुरा जन तुमको पळून इन्स्पिरेशन घेऊ का की तांकां फॅमिलीक तुम्ही आय थिंक रामकृष्ण प्रभूजी त्यांनी स्टार्ट केलें सो तुम्ही इन्वॉल्व जाल्याची सो तशीच तुमगेल बहिणी तांगेल बहिणी पुरा वट्ट आय थिंक पुरा जनाक एक भगवद्गीता एक म्हळ्यार एक तांकां खुशीचे वच्चे पुरो पारायण करचे केन्ना एकादशी येता म्हणून सो तुमगेल निमित्त तुमगेल फुल्ल फॅमिली एक भगवत कृष्णाला तसं म्हणता कृष्णाला एक आशीर्वाद तसंच प्रति एकादशी का तुम्ही चुक्कन असे फॉलो करता असची भगवद्गीता पारायण सो भगवान पुराणा कोंकणी तर्फे मस्त मस्त धन्यवाद त्याची सो अशींची मुखारी तुमगेल ह्या सेवा कंटिन्यू करूंची म्हणून म्हणून घेता. हरे कृष्णा. सो आता दोन्ही चॅप्टर सांगू येतं सची रामकृष्ण प्रभुजी आणि हांगे टीम. हरे कृष्ण प्रभुजी. हरे कृष्ण माताजी. हरे कृष्णा. दोन्ही चॅप्टर सांख्य योग संजय येते सची स्टार्टिंग आक भक्त तेजस श्रेयस राधिका शानबाग माताजी आणि श्लोका नंबर 1 ते 9 तशी भक्ती निशा राजा प्रभू अँड राधिका माताजी 10 ते 17 तशी नलिनाम्मा माताजी अँड टीम तांगेले श्लोका 18 ते 28 तशी निर्मला माताजी आणि सुरेश प्रभूजी एकूण 29 to 34 तशी सूर्यकला माताजी 35 and 36
दिव्या माताजी 37 and 38, भक्त आयुष लोकेश प्रभुजी वृद्धी 39 to 45, तशीची जयेश प्रभुजी आणि जागृती माताजी 46 to 51, सुरेखा माताजी 52 to 55, ममता माताजी 56 to 59, तशी भक्त शुभम साक्षी शशिकला 60 to 64, तशीची हाम आणि आमगेल टीमा 65 to 72. हरे कृष्णा. Over to you, Tejas. हरे कृष्णा. वसुदेवसुतं देवं कंसचानूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्. ॐ श्री परमात्मने नमः. अथ द्वितीयोऽध्यायः. सांख्ययोगः. संजय उवाच तं तथा कृपयाविष्टा मश्रुपूर्णाकुलेक्षणम् विषीदन्तमिदं वाक्यमुवाच मधुसूदना. श्रीभगवानुवाच कुतस्त्वा कल्मषमिदं विषमे समुपस्थितिम् अनार्याजुष्टमस्वर्गामकीर्तिकरमर्जुन. क्लैबं पार्थ नयित्वायुपपद्यते क्षुद्रं हृदय दौर्बल्यं क्षतोत्तिष्ठं परन्तप. अर्जुन उवाच कथं भीष्मं महासङ्ख्ये द्रोणं च मधुसूदन इषुभिः प्रतियोत्स्यामि पूजारवरिसूदन. गुरून् हत्वा महानुभावान् श्रेयो भोक्तुं वैक्यमपि अलोके हत्वार्थकामोऽस्तु गुरूनिहैव भुञ्जीय भोगान् प्रगद्नात् न चैतद्विद्मा कतरन्न करीयो यद्वा जयेमा यदि वा न जयेयु यानेव हत्वा न जिजीवशाम स्तेव स्थिता प्रमुखे दातराष्ट्रा. कार्पण्यदोषोपहतस्वभावा प्रपश्यामि त्वा धर्मं सम्पूर्णचेता यश्चैव स्थानिश्च ब्रूहि तन्मे शिष्यस्तेऽहं शाधिमां त्वा प्रपन्नं न हि प्रपश्यामि मां मानुद्यादष्टोकमुश्च नवीन्द्रियाणम् अवाप्य गुरुमावसपत्नमन्त्रम् राजा सुराणामपि चादितपत्यम्. हरे कृष्ण. हरे कृष्ण. संजय उवाच एवमुक्त्वा ऋषिकेशं गुडाकेशः परन्तप न योत्स्न इति गोविन्द मुक्ततूष्णीं बभूवः. हरे कृष्ण. तमुवाच ऋषिकेश प्रहसन्निव भारत सेनयोरुभयोर्मध्ये विषीदन्तमिदं वचः. श्रीभगवानुवाच अशोच्यानन्वशोचस्त्वं प्रज्ञावादांश्च भाषसे गतासु न गतासूंश्च नानुशोचन्ति पंडिताः. न त्वेवाहं जातु नासं न त्वं नेमे जनाधिपाः न चैव न भविष्यामः सर्वे वयमतः परम्. देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा
तथा देहान्तरप्राप्तेर्धीरस्तत्र न मुह्यति। मात्रा स्पर्शास्तु कौन्तेय शीतोष्णसुखदुःखदाः आगमापायिनो नित्या स्तांस्तितिक्षस्व भारत। यं हि न व्यथयन्त्येते पुरुषं पुरुषर्षभ समदुःखसुखं धीरं सोऽमृतत्वाय कल्पते। नासतो विद्यते भावो नाभावो विद्यते सतः उभयोरपि द्रष्टोऽन्त स्त्वन्नयोस्तत्त्वदर्शिभिः। अविनाशि तु तद्विद्धि येन सर्वमिदं ततं विनाशमव्ययस्यास्य नश्चित् कर्तुमर्हति। हरे कृष्णा। हरे कृष्ण। अंतवंत इमे देहा नित्यसोक्ता शरीरिण अनाशिनो प्रमेयस्य तस्माद्युध्यस्व भारत। एनं वेति हन्तारं यश्चैनं मन्यते हतम् उभौ तौ न विजानीतो नायं हन्ति न हन्यते। न जायते म्रियते वा कदाचित् नायं भूत्वा भविता वा न भूय। अजो नित्यशाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे। वेदाविनाशिनं नित्यं य एनमजमव्ययम्। कथं स पुरुषः पार्थ कं घातयति हन्तकम्। श्वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णा नन्यानि संयाति नवानि देहि। हरे कृष्ण। हरे कृष्ण। नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावक न चैन क्लेदयन्त्यापो न शोषयति मारुतः। अच्छेद्योऽयमदाह्योऽयं क्लेद्यो शिष्य एव च नित्यसर्वगतस्थाणुरचलोऽयं सनातनम्। अव्यक्तोऽयमचिन्त्योऽयं विकार्योऽयमचारत तस्मादेव विचिन्त्यत्वेन नानुशोचितुमर्हसि। अथ चैनं नित्यजातं नित्यवा मनसे स्मृतं तथापि तं महाभावो नैवं शोचितुमर्हसि। जातस्य हि ध्रुवो मृत्यु ध्रुवं जन्म मृत्युस तस्माद् परिहार्येथे न तं शोचितुमर्हसि। अव्यक्तानि दीना भूतानि व्यक्तमध्यानि भारत अव्यक्तनिधनान्येव तत्र का परियेदेवना। हरे कृष्ण। हरे कृष्ण। आचार्यवर्चसति कच्छेदेनम् आचार्यवदति तैव चान्य आचार्यवचनेनं शृणोति श्रुत्वाशेनं वेद न चैव कश्चित्। देहि नित्यममवदोऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि। स्वधर्ममपि चावेक्ष्य न विकम्पितुमर्हसि। धर्म्यादियुद्धश्चर्यो नत्यक्षत्रियस्य न विद्यते। यद्राश्चैव चोपपन्न स्वर्गद्वारामपावृतम् सुखीन क्षत्रिय पार्था लभते युद्धमिदर्शनम्। हरे कृष्ण। हरे कृष्ण।
अथ चेत्त्वमिमं धर्म्यं सङ्ग्रामं न करिष्यसि ततः सधर्मं कीर्ति च हित्वा पापमवाप्स्यसि अकीर्ति चापि भूतानि कथयिष्यन्ति ते व्ययाम् संभाविसत्याचारकीर्ति मरणादतिरिच्यते। हरे कृष्ण। हरे कृष्णा। हरे कृष्णा। हाँ सांकल। हाँ भयाद्रणा दुपरतं मत्स्यन्ते त्वा महारथाः एकाञ्च त्वबहुमतो भूत्वा यास्यसि लाघवम् अवाच्यवादांश च बहुन वदन्ति तवाहिता निन्दन्तस्तव सामर्थ्यं तो दुःखतरं नु किम्। हरे कृष्णा। हरे कृष्णा। स्टार्ट करें। हरे कृष्णा। हतो वा प्राप्स्यसि स्वर्गं जित्वा वा भोक्ष्यसे महीम् तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः सुखदुःखे समे कृत्वा लाभालाभौ जयजयौ ततो युद्धाय युज्यस्व नैवं पापं वाप्स्यसि। हरे कृष्णा। हरे कृष्णा। एषा ते विहिता सांख्ये बुद्धिर्योगे त्विमां शृणु बुद्ध्या युक्तो यया पार्थ कर्मबद्धं प्रहास्यसि नेहाभिक्रमनोषोऽस्ति प्रत्यवायो न विद्यते स्वल्पम् अस्य धर्मस्य त्रायते महतो भयात् व्यवसायात्मिका बुद्धि रेकेह कुरु नन्दन बहुशाखाह्यनन्तश्च बुद्धयो व्यवसायिना। हरे कृष्णा। हरे कृष्णा। यामिमां पुष्पितां वाचं प्रवर्तन्त्य विपिष्टितः वेदवादरतः पार्थ नान्यदस्तीतिवादिनः कामात्मानः स्वर्गपरा जन्मकर्मफलप्रदां क्रियाविशेषबहुलां भोगैश्वर्यगतिं प्रति भोगैश्वर्यप्रसक्तानां तयापहृतचेतसां व्यवसायात्मिका बुद्धिः समाधौ न विधीयते त्रैगुण्यविषया वेदा निस्त्रैगुण्यो भवार्जुन नित्वन्तो नित्यसत्त्वस्थो निर्योगे क्षेम आत्मवान्। हरे कृष्णा। हरे कृष्णा। यावानर्थ उदापाने सर्वतः सम्प्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भू मा ते सङ्गोऽस्त्वकर्मणि योगस्थः कुरु कर्माणि संगम त्यक्त्वा धनंजय सिद्ध सिद्धो समो भूत्वा समुत्वं योग उच्यते। हरे कृष्णा। दूरेण जवरं कर्म बुद्धियोगा धनंजय
बुद्धौ शरणमन्विच्छ कृपणाफलहेतवा बुद्धियुक्तो जहातीह उभे सुकृतदुष्कृते तस्माद्योगाय युज्यस्व योगः कर्मसु कौशलम् कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्मबन्धविनिर्मुक्ताः पदं गच्छन्त्यनामयम्। हरे कृष्णा। हरे कृष्णा। यदा ते मोहकलिलं बुद्धिव्यथितश्रष्यति तदा गन्तास्ति निर्वेदं श्रोतव्यश्रुतस्य श्रुतिप्रिपन्निपन्ना ते यदा स्थाति निश्चला समाधा अचला बुद्धि तदा योगमव्यापसि। अर्जुन उवाच स्थितप्रज्ञस्य का भाषा समाधिस्थस्य केशव स्थितति किं प्रभाषेत मासित व्रजिति किमम्। श्रीभगवानुवाच प्रजाहाति यदा कामन् सर्वान् पार्थमनोगताम् आत्मन्येवात्मान् तुष्ट स्थितप्रज्ञस्तदोच्यते। हरे कृष्णा। हरे कृष्णा। दुःखेष्वनुद्विग्मग्ना सुखेषु विगतस्पृहा वितरागभयक्रोधः स्थितधीर्मुनिरुच्यते। यः सर्वात्र नभ्यस्नेहस्तत्राप्य शुभाशुभम् नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता। यदा संहरते चायं कूर्मो आङ्गनिवः सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता। विषया विनिवर्तन्ते निराहारस्य देहिनः रसवर्जं रसोऽप्यस्य परं दृष्ट्वा निवर्तते। हरे कृष्णा। हरे कृष्णा. शुभम. हा म्हण रे. हा सांग. हा खय पर्यंत 62 यत. हरे कृष्णा. 62-64. हा यत. हरे कृष्णा. यत तो ह्यपि कौन्तेय पुरुषस्य विपश्चितः इन्द्रियाणि प्रमाथीनि हरन्ति प्रसभं मनः तानि सर्वाणि संयम्य युक्त आसित मत्परः वशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ध्यायतो विषयान् पुंसः संगस्तेषु उपजायते संगात् संजायते कामः कामात् क्रोधाभिजायते क्रोधात् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति रागद्वेषो वियुक्तस्तु विषयान् इन्द्रियैश्चरन् आत्मवैश्चर्यविधेयात्मा प्रसादम् अधिगच्छति। हरे कृष्णा. हरे कृष्णा. प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचेतसो ह्याशो बुद्धिपर्यवतिष्ठते नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना न चाभवयतः शान्तिरशान्तस्य कुतः सुखम्.
इन्द्रियाणामीचरताम् यन्मनोनुविधीयते तदस्य हरति प्रज्ञाम् वायुर्नावमिवाम्भति। हरे कृष्णा। तस्माद्यस्य महाभावो निगृहीतानि सर्वश इन्द्रियाणीन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता या निशा सर्वभूतानां तस्यां जागर्ति संयमी यस्यां जागृति भूतानि सा निशा पश्यतो मुने। हरे कृष्णा। हरे कृष्णा। आपूर्यमाणम् अचल प्रतिष्ठम् समुद्रपाः प्रविशन्ति यद्वैत् तद्वैतमायं प्रविशन्ति सर्वे स शान्तिमाप्नोति न कामकामी विहाय कामान्य सर्वान् पुमां शरति निष्क्रियः निर्ममो निरहङ्कारः च शान्तिम् अधिगच्छति। एष ब्राह्मी स्थितिः पार्थ नैनां प्राप्य विमुह्यति स्थित्व्यात्यामन्तकालेऽपि ब्रह्मनिर्वाणं रेच्यते। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे सांख्ययोगो नाम द्वितीयोऽध्यायः। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम राम हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम राम हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। हरे कृष्णा। आयचे आमगेले टिमाक न्यूली जॉइन जाल्ले दिव्या माताजी आणि सूर्यकला माताजी तशीची आयचे आमगेले बाग सगळे स्तोत्र सांगिले भक्त भक्त तेजस भक्त श्रेयस राधिका माताजी भक्ती राधिका कामत माताजी तशी नलिनम्मा माताजी तशी मंगेश प्रभूजी निर्मला माताजी सुरेश प्रभूजी तशीची लोकेश प्रभूजी वृद्धी माताजी जयेश प्रभूजी जागृती माताजी सुरेखा माताजी ममता माताजी तशीची मंगला माताजी तशी चंद्रिका तशी रचना भक्तीन रचना आणि सर्वांनी चंद्रितीनं आजी स्तोत्र पठण केल्लें आसा भगवद्गीता पठण केल्लें आसा आमगे खंयची चूक जाल्यार तरी आमकां क्षम कर खावन आमी संताची आमके चान्स दिल्ले चॅप्टर 1 आनी चॅप्टर 2 आमकां वाचक चान्स दिल्ले विद्यापय माताजी आमकां तुमकां मस्त मस्त धन्यवाद। तशी माया नायक माताजी भारती पै माताजी सर्वांक आमगेले सगळे माताजी आमगे दंडवत प्रणाम। हरे कृष्णा। हरे कृष्ण। हरे कृष्ण प्रभुजी आमगे तिनी नाव आमी तुमकां हांव तुमकां धन्यवाद दिता। सो तुमगे पुरा फॅमिली तुमगे दिगळ लिस्ट करता की म्हणना पुरा जाला वजित सो एक पण तुम्ही अलॉट केल की इमिडिएटली व्हेरी नेक्स्ट डे आमगेले तेच काम गेले अलॉटमेंट फॉलो अप करता प्रत्येक करता तुमकां तितलें काम आसा आमगे जस्ट आमी अलॉट करची मात्र तुमी निमगे दिवचें तुमकां तितलें काम आसा आमगेल भाग्य चान्स आमगेल भाग्य प्रभुजी भगवत पुराणा कोंकणीतनी तें स्टार्ट केलें तुम्ही पुरा जन चंदायर मुखार व्हरता आसचे तुमगेल सहकारान हम तो काही है ना कसं म्हणतं नेक्स्ट आणि कसं एक उत्तर ना तुमगेल पुरा तुम्ही इतले जन कोऑर्डिनेटर्स पुरा हम तो पार्टिसिपेट करून मस्त आमकां
हे करता सच मुखार व्हरच्याक. सो मस्त मस्त धन्यवाद तुमका भगवत पुराण कोंकणी तर्फे तुमगे पुरा जना फॅमिली मनस्पूर्वक हांव स्वागत करता, वंदन देता. हरे कृष्ण. अशी तुमगे सेवा कंटिन्यू करत राहा. हरे कृष्ण. सो आता मी 3 अध्यायावच्या कर्मयोग हे मंदाकिनी मधुरा हरग्रेस मधुरा मंदाकिनी माताजी ತಂಗೆಲೆ ನನಗೆ ಚಾಪ್ಟರ್ सो ತಂಗೆ ಟಿ ಮಾಕ ಮಾಪೈತಾ. हरे कृष्ण. 1 to 5 कल्पनाराव माताजी, 6 to 10 पूर्णिमा शनि माताजी, 11 to 15 मधुमती शनि माताजी, 16 to 20 प्रियाकिनी माताजी, 21 to 22 लक्षण्याकिनी माताजी, लक्षण्याकिनी, 23 to 27 मधुप्रिया शनि माताजी, 28 to 32 गायत्री कामत माताजी, 33 to 37 क्षमा शनि, 38 to 42 पूनम किनी माताजी. हरे कृष्णा. कल्पनाराव माताजी तुम्ही स्टार्ट करूया. हरे कृष्णा. ओम नमो भगवते वासुदेवाय. अथ तृतीयोऽध्यायः कर्मयोगः. अर्जुन उवाच ज्यायसि चेत् कर्मणस्ते मता बुद्धिर्जनार्दन तत्किं कर्मणि घोरे मां नियोजयसि केशव. व्यामिश्रेणेव वाक्येन बुद्धिं मोहयसीव मे तदेकं वद निश्चित्य येन श्रेयोऽहमाप्नुयाम्. श्रीभगवानुवाच लोकेऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ. ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनां. न कर्मणामनारम्भात् नैष्कर्म्यं पुरुषोऽश्नुते न च सन्न्यासनादेव सिद्धिं समधिगच्छति. न हि कश्चित् क्षणमपि जातु निष्ठत्य कर्मकृत् कार्यते यवशः कर्म सर्वः प्रकृतिर्जैर्गुणैः. हरे कृष्णा. हरे कृष्णा. कर्मेन्द्रियाणि संयम्य य आस्ते मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा मिथ्याचारः उच्यते. यस्त्विन्द्रियाणि मनसा नियम्यारभतेऽर्जुन कर्मेन्द्रियै कर्मयोगम् असक्तः स विशिष्यते. नियतं कुरु कर्मत्वं कर्म ज्यायो ह्यकर्मणः शरीरयात्रापि च ते न प्रसिद्धेद कर्मणः. यज्ञातात् कर्मणोऽन्यत्र लोकोऽयं कर्म बन्धनः. तदर्थं कर्म कौन्तेय मुक्तसङ्गसमाचर. सह यज्ञा प्रजा सृष्ट्वा पुरोवाच प्रजापतिः अनेन प्रसिविष्यध्वम् एषवोत्तिष्ठ कामधुक्. हरे कृष्णा. हरे कृष्णा. देवान् भावयतानेन ते देवा भावयन्तु वः. परस्परं भावयन्तः श्रेयः परमवाप्स्यताम्. इष्टान् भोगानि वो देवा दास्यन्ते यज्ञभाविताः. तैतत्तान् प्रदायैभ्यो यो भुङ्क्ते तेन एव सः. यज्ञशिष्टाशिनः सन्तो मुच्यन्ते सर्वकिल्बिषैः. भुञ्जते ते त्वगं पापा ये पचन्त्यात्मकारणात्. अन्नात् भवन्ति भूतानि पर्जन्यादन्नसम्भवः. यज्ञात् भवति पर्जन्यो यज्ञकर्मसमुद्भवः. कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षरसमुद्भवम्. तस्मात् सर्वगतं ब्रह्मा नित्यं यज्ञे प्रतिष्ठितम्. हरे कृष्णा. हरे कृष्णा. एवं प्रवर्तितं चक्रं नानुवर्तयतीह यः अघायुरिन्द्रियारावो मोघं पार्थ स जीवति. यस्त्वात्मरतिरेव स्यात् आत्मतृप्तश्च मानवः
आत्मन्नेव च सन्तुष्टस्य कार्यं न विद्यते नैव तस्य कृतेनार्थो न कृतेनेह कश्चन न चास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रयः तस्मादसक्तः सततं कार्यं कर्म समाचर असक्तो ह्याचरन् कर्म परमाप्नोति पुरुषः कर्मण्यैव हि संसिद्धिम् आस्थिता जनकादयः लोकसङ्ग्रहमेवापि सम्पश्यन् कर्तुमर्हसि यद्यदाचरति श्रेष्ठ अस्तदेवेतरो जनः स प्रमाणं करुते लोकस्तदनुवर्तते हरे कृष्ण हरे कृष्ण यदि ह्यहं न वर्तेयं जातु कर्माण्यतान्द्रितः मम वर्तमानुवर्तन्ते मनुष्य पार्थ सर्वशः उत्सिदेयुर्मे लोका न कुर्यां कर्म चेदहम् शङ्करस्य च कर्तास्याम् उपाहन्यमिमे प्रजाः सक्ता कर्माण्य विद्वांसो यथा कुर्वन्ति भारत कुर्याद् विद्वांस तथा सक्ताः चिकीर्षुर्लोकसङ्ग्रहम् न बुद्धिभेदं ज्ञानायेत् अज्ञानं कर्म संहिनाम् जोषायेत् सर्वकर्माणि विद्वान् युक्ता समाचरन् प्रकृते क्रियामणानि गुणे कर्माणि सर्वशः अहंकारा विमूढात्मा कर्ताहम् इति मन्यते हरे कृष्ण हरे कृष्ण तत्त्ववित्तु महाबाहो गुणकर्मविभागयोः गुणागुणेषु वर्तन्त इति मत्वा न सज्जते प्रकृते गुणसम्मूढा सज्जन्ते गुणकर्मसु तान् कृष्णविदो मन्दान् कृष्णविन्न विचालयेत् मयि सर्वाणि कर्माणि सन्न्यस्याध्यात्मचेतसा निराशीर्निर्ममो भूत्वा युद्धस्व विगतज्वरः ये मे मतमिदं नित्यम् अनुतिष्ठन्ति मानवाः श्रद्धावन्तो न सूयन्तो मुच्यन्ते तेऽपि कर्मभिः ये त्वेतदभ्यसूयन्तो नानुतिष्ठन्ति मे मतम् सर्वज्ञानविमूढांस्तान् विद्धि नष्टान चेतसः हरे कृष्ण हरे कृष्ण सदृशं चेष्टते स्वस्याः प्रकृतिर्ज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रहः किं करिष्यति इन्द्रियस्येन्द्रियस्यार्थे रागद्वेषौ व्यवस्थितौ तयोर्नवशमागच्छेत् तौ ह्यस्य परिपन्थिनौ श्रेयान् स्वधर्मो विगुणः परधर्मात् स्वनुष्ठितात् स्वधर्मे निधनं श्रेयः परधर्मो भयावहः अर्जुन उवाच अथ केन प्रयुक्तोऽयं पापं चरति पूरुषः अनिच्छिन्नपि वाष्णेय बलादिव नियोजितः श्रीभगवानुवाच काम एष क्रोध एष रजोगुणसमुद्भवः महाशनो महापाप्मा विद्धेनमिह वैरिणम् हरे कृष्ण हरे कृष्ण धूमेनाव्रियते वह्निः यथादर्शो मलेन च यथोल्बेनावृतो गर्भः तथा तेनेदमावृतम् आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय दुष्पुरेणानलेन च इन्द्रियाणि मनोबुद्धिः अस्याधिष्ठानमुच्यते एतैर्विमोहयत्येष ज्ञानमावृत्य देहिनम्
तस्मात् त्वमिन्द्रियाण्यादौ नियम्य भरतर्षभ पाप्मानं प्रजहीयेनं ज्ञानविज्ञाननाशनम् इन्द्रियाणि पराण्याहुः इन्द्रियेभ्यः परं मनः मनसस्तु परा बुद्धिः यो बुद्धे परतस्तु सः एवं बुद्धे परं बुद्ध्वा संस्तभ्यात्मानमात्मना जहि शत्रुं महाबाहो कामरूपं दुरासदम् ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मयोगो नाम तृतीयोऽध्यायः। हरे कृष्ण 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 हरे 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 राम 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 हरे हरे। हरे कृष्ण। ಹರೇ ಕೃಷ್ಣ. ಮಸ್ತ್ ಮಸ್ತ್ ಧನ್ಯವಾದ ಮಧುರ ಮಂದಾಕಿನಿ ಮಾತಾಜಿ ತಂಗಿ ಟೀಮಾಕ ಕಲ್ಪರಾವ್ ಮಾತಾಜಿ, ಪೂರ್ಣಿಮಾಶ್ರಣಿ ಮಾತಾಜಿ, ಮಧುಮತಿ ಶನಿ ಮಾತಾಜಿ, ಪ್ರಿಯಾಕಿನಿ ಮಾತಾಜಿ, ಲಕ್ಷಣ್ಯಾಕಿನಿ ಮಾತಾಜಿ, ಮಧುಪ್ರಿಯಾ ಶನಿ ಮಾತಾಜಿ, गायत्री कामत माताजी, क्षमा शनी, पूनम किनी माताजी. हरे कृष्णा. तुमको पूरा जन भारी चंदकोन ऍज युजुअल प्रति एकादशी तुम्ही कशी चंदकोन माझी तकी तशी ह्या एकादशी का तुम्ही चंदको तुम्ही साव दिला तुमको मस्त मस्त धन्यवाद. कशींची मधुर मंदाकिनी माताजी तानी तंगे साव कंटिन्यू करता जी तुमका भगवत पुराण कोकणी तर्फे मस्त मस्त धन्यवाद. हरे कृष्णा. सो आता मी सरी अध्यायवच्चा हे संगू यत्तसची रश्मी भट माताजीने हंगेला चिरडुವ. हरे कृष्णा. रश्मी भट माताजी. हरे कृष्णा. वैष्णवी पै लीड करता. हरे कृष्णा. स्टार्ट करा मत. हरे कृष्णा. आजी तुमकेल मुकारी ज्ञान योग चतुर्थोध्याय सांगू एत्त सची भक्त दैविक क्षणै 1 to 9 भक्त अमूर्त प्रभु 10 to 14 भक्तिन प्रेरणा 15 to 19 भक्तिन प्रणम्या 20 to 24 भक्तिन वैष्णवी पै तहावा 25 to 29 भक्तिन रचना पै 30 to 34 भक्तिन आद्या नायक 35 to 39 भक्तिन आर्या नायक 40 to 42. दैविक तू स्टार्ट करूयात. हरे कृष्णा. ओम श्री परमात्मने नमः. श्रीमद्भगवद्गीता अथ चतुर्थोऽध्यायः ज्ञानकर्मसन्न्यासयोगः. श्रीभगवान् उवाच इमं विवस्वते योगं प्रोक्तवानहमव्ययम् विवस्वान्मनवे प्राह मनुरिष्क्वा कवे ब्रवीत् एवं परम्परा प्राप्तम् इमं राजर्षयो विदुः स कालेनेह महता योगो नष्टः परन्तप स एवायं मया तेद्य योग प्रोक्ता पुरातनः भक्तोऽसि मे सखा चेति रहस्यं हेतुदुत्तमम्. अर्जुन उवाच अपरं भवतो जन्म परं जन्म विवस्वतः कथमेतद्विजानीयाम् त्वमादौ प्रोक्तवानिति. श्रीभगवान् उवाच बहूनि मे व्यतीतानि जन्मानि तव चार्जुन तान्यहं वेद सर्वाणि न त्वं वेत्थ परन्तप अजोऽपि सन्नव्ययात्मा भूतानामीश्वरोऽपि सन् प्रकृतिं स्वामधिष्ठाय सम्भवाम्यात्ममायया यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानावधर्मस्य तदात्मानं सृजाम्यहम् परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय संभवामि युगे युगे जन्म कर्म च मे दिव्यम् एवं यो वेति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नैति मामेति सोऽर्जुन. हरे कृष्णा. हरे कृष्णा. वितरागभयक्रोधा मन्मया मामुपाश्रिताः
बहवो ज्ञानतपसा पूता मद्भावमागताः ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहम् मम अनुवर्तन्ते मनुष्यः पार्थ सर्वशः काङ्क्षतः कर्मणां सिद्धिं यजन्त इह देवताः क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजा चातुर्वर्ण्यं मया सृष्टं गुणः कर्म विभागशः तस्यैकर्तारमपि मां विद्यकर्तारमव्ययम् न मा कर्माणि लिम्पन्ति न मे कर्मफले स्पृहा इति मां योऽभिजानाति कर्मभिर्न स बध्यते। हरे कृष्णा। हरे कृष्णा। एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मैव तस्मात् त्वं पूर्वतरं कृतं किं कर्म किमकर्मेति कवयोऽप्यत्र मोहिताः तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्ष्यसे शुभात् कर्मणो यपि बोधव्यं च विकर्मणः अकर्मणश्च बोधव्यं गहना कर्मणो गति कर्मण्यकर्मय पश्यत् अकर्मणि च कर्मयः स बुद्धिमान् मनुष्येषु स युक्त कृष्ण कर्म कृत् यस्य सर्वे समारम्भाः कामसङ्कल्पवर्जिताः ज्ञानाग्निदग्धकर्माणां तमाहु पण्डितां बुधाः। हरे कृष्ण। हरे कृष्ण। त्यक्त्वा कर्मफलासङ्गं नित्यतृप्तो निराश्रयः कर्मण्यभिप्रवृद्धोऽपि नैव किञ्चित् करोति सः निराशीर्य सचित्तात्मा त्यक्त सर्वपरिग्रहः शारीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषम् यज्जिच्छालाभसन्तुष्टो द्वन्द्वातुतो विमत्सरः समसिद्धौ च विश्वापि न निबध्यते गतसङ्गस्य मुक्तस्य ज्ञानवस्थितश्चेतसः यज्ञयाचरथ कर्म समग्रं प्रविलीयते ब्रह्मार्पणं ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्म कर्म समाधिना। हरे कृष्ण। हरे कृष्ण। दैवमेवापरे यज्ञं योगिनः पर्युपासते ब्रह्माज्ञावपरे यज्ञं यज्ञेनैवोपजुह्वति श्रोत्रादीनीन्द्रियाण्यन्ये संयमाग्निषु जुह्वति शब्दादीन् विषयानन्य इन्द्रियाग्निषु जुह्वति सर्वाणीन्द्रियकर्माणि प्राणकर्माणि चापरे आत्मसंयमयोगाग्नौ जुह्वति ज्ञानदीपिते द्रव्ययज्ञास्तपो यज्ञाः हरे कृष्ण। दैवमेवापरे यज्ञं योगिनः पर्युपासते ब्रह्माज्ञावपरे यज्ञं यज्ञेनैवोपजुह्वति श्रोत्रादीनीन्द्रियाण्यन्ये संयमाग्निषु जुह्वति शब्दादीन् विषयानन्य इन्द्रियाग्निषु जुह्वति सर्वाणीन्द्रियकर्माणि प्राणकर्माणि चापरे
आत्मसंयमयोगाग्नौ जुह्वति ज्ञानदीपिते द्रव्ययज्ञास्तपो यज्ञाः योगयज्ञास्तथा परे स्वाध्यायज्ञानयज्ञाश्च यतयः संश्रितव्रताः अपाने जुह्वति प्राणं प्राणे पानं तथा परे प्राणापानगतिरुद्ध्वा प्राणायामपरायणाः अपरे नियताहारा प्राणान् प्राणेषु जुह्वति सर्वेऽप्येते यज्ञविदो यज्ञक्षपितकल्मषाः यज्ञशिष्टामृतभुजो यान्ति ब्रह्मा सनातनं नायं लोकोऽस्त्य यज्ञस्य कुतोऽन्यः कुरु सत्तमा एवं बहुविधा यज्ञाः वितता ब्रह्मणो मुखे कर्माजान् विद्दितान् सर्वान् एवं ज्ञात्वा विमोक्ष्यसे श्रेयान् द्रव्यमयाद्यज्ञात् ज्ञानयज्ञः परन्तप सर्वं कर्माखिलं पार्थ ज्ञाने परिसमाप्यते तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया उपदेक्षन्ति ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः। हरे कृष्ण। हरे कृष्ण। यज्ञात्वा न पुनर्मोहम् एवं यास्यसि पाण्डव येन भूतान्यशेषेण द्रक्ष्यस्यात्मन्यथो मयि अपि चेदसि पापेभ्यः सर्वेभ्यः पापकृत्तमः सर्वं ज्ञानप्लवेनैव वृजिनं सन्तरिष्यसि यथैदांसि समिद्धोऽग्निः भस्मसात् कुरुतेऽर्जुन ज्ञानाग्निः सर्वकर्माणि भस्मसात् कुरुते तथा न हि ज्ञानेन सदृशं पवित्रमिह विद्यते तत्स्वयं योगसंसिद्धः कालेनात्मनि विन्दति श्रद्धावान् लभते ज्ञानं तत्परः संयतेन्द्रियः ज्ञानं लब्ध्वा परां शान्तिम् अचिरेणाधिगच्छति। हरे कृष्ण। हरे कृष्ण। अज्ञाश्च श्रद्धधानश्च संशयात्मा विनश्यति नायं लोकोऽस्ति न परो न सुखं संशयात्मनः योगसन्न्यस्तकर्माणं ज्ञानसञ्छिन्नसंशयम् आत्मवन्तं न कर्माणि निबध्नन्ति धनञ्जय तस्मादज्ञानसम्भूतं हृत्स्थं ज्ञानासीनात्मनः चित्त्वैनं संशयं योगम् आत्तिष्ठोत्तिष्ठ भारत। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे ज्ञानकर्म संन्यास्य योगो नाम चतुर्थोऽध्यायः। ओम श्रीकृष्णार्पणमस्तु। हरे कृष्ण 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 हरे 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 राम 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 हरे हरे। हरे कृष्ण। हरे कृष्ण। आज आमका चतुर्थोध्याय ज्ञान योग पारायण करूक अवकाश दिलेला भागवत पुराण कोंकणी तशीची रश्मी भट माताजी हांका मस्त मस्त धन्यवाद। हरे कृष्ण। हरे कृष्ण मस्त मस्त धन्यवाद आपास भागवत प्राणी कोंकणी सांगका एक चरडू माका अवकाश दिलेलेक रा चरडू ಒಂದ್ ಬಾರಿ ಚಂದಕೋಲ್ सांगला मस्त मस्त धन्यवाद। हरे कृष्ण। हरे कृष्ण रश्मी भट माताजी तुमको धन्यवाद। तुम्ही चरडू वाक प्रति एकादशी करते का अंकेक पटन कोणच्या अवकाश घेता चरडू भारी चंदकोन सांगता डाउट ना चंदकोन या बधारी असं नाही मिस्टेक जाण भारी चंदकोन सांगता तुम्ही अशीच
तुम्ही उत्साह कंटिन्यू करा म्हणून हांव निमंत्रण घेता. भगवत पुराण कोंकणी तर्फेन पूर्ण चेडू पूर्वक हांव वंदन करता. हरे कृष्ण. आता मी पंचा चॅप्टर वच्चा हे सांगू येतसची प्रतिभा नायकनी हांगे टीमा. हरे कृष्ण माताजी. हरे कृष्ण. आज आम्ही पंच अध्याय सांगू आसती. 1 to 4 किरण पै, 5 to 8 सुधा कामत, 9 to 12 प्रभा कामत, 16 शैला किणी, 17 to 20 रश्मि पै, 21 to 23 दीपिका शणै, 24 to 26 शांति पै आणि 27 to 29 शैला पै. अथ पंचमोऽध्यायः कर्म संन्यास योगः. अर्जुन उवाच संन्यासं कर्मणां कृष्ण पुनर्योगं च संशसि यच्छ्रेयः एतयोरेकं तन्मे ब्रूहि सुनिश्चितम्. श्रीभगवान् उवाच संन्यासः कर्मयोगश्च निःश्रेयसो तयोस्तु कर्म संन्यासात् कर्मयोगो विशिष्यते. ज्ञेयः स नित्यसन्न्यासी यो न काङ्क्षति निर्द्वन्द्वो हि महाबाहो सुखं बन्धात्ममुच्यते. साङ्ख्ययोगो बृहद्बालाः प्रवदन्ति न पण्डिताः एकमप्यास्थितः सम्यक् उभयोर्विदन्ते फलम्. हरे कृष्ण. हरे कृष्ण. यत्साङ्ख्यै प्राप्यते स्थानं तद्योगैरपि गम्यते. एकं साङ्ख्यं च योगं च यः पश्यति स पश्यति. न्यासस्तु महाबाहो दुःखमाप्तुमयोगतः. योगयुक्तो मुनिर्ब्रह्मा न चिरेणाधिगच्छति. योगयुक्तो विशुद्धात्मा विजितात्मा केन्द्रिया सर्वभूतात्मा कुर्वन्नपि न लिप्यते. नैव किञ्चित् करोमीति युक्तो मन्यते तत्त्ववित्. पश्यन् शृण्वन् स्पृशन् जिघ्रन् अश्नन् पश्यन् स्वप्नन् श्वासन् प्रलपन्. हरे कृष्ण. प्रलपन् विसृजन् गणन् उन्मिषन्निशन्नपि इन्द्रियाणीन्द्रियार्थेषु वर्तन्त इति धारयन् ब्रह्मण्याध्याय कर्माणि सङ्गं त्यक्त्वा करोति यः लिप्यते न स पापेन पद्मपत्रमिवाम्बसा. कायेन मनसा बुद्ध्या केवलेन्द्रियैरपि योगिनः कर्म कुर्वन्ति सङ्गं त्यक्त्वात्मशुद्धये. दुःखकर्मफलं त्यक्त्वा शान्तिमाप्नोति नैतिकीम्. अयोगकामकारेण फले सक्तो निबध्यते. हरे कृष्ण. हरे कृष्ण. सर्वकर्माणि मनसा सन्न्यस्यास्ते सुखं वशी नवद्वारे पुरे देहि नैव कुर्वन्न कारयन् न कृत्युत्तम न कर्माणि लोकस्य सृजति प्रभुः न कर्मफलसंयोगं स्वभावस्तु प्रवर्तते. न दत्ते कस्यचित् पापं न चैव सुकृतं विभुः अज्ञानेनावृतं ज्ञानं तेन मुह्यन्ति जन्तवः. ज्ञानेन तु तदज्ञानं येषां नाशितमात्मनः तेषामादित्यवज्ञानं प्रकाशयति तत्परम्. हरे कृष्ण. तद्बुद्धया सतात्मानः तन्निष्ठा सत्परायणः गच्छन्ते पुनरावर्तिं ज्ञाननिर्धूतकल्मषाः. विद्या विनय संपन्ने
ब्राह्मणे गविहस्तिनि शुनिश्चैव श्वपाके च पंडिता समदर्शिनः इहैव तेर्जित सर्गो येषां साम्ये स्थितं मनः निर्दोषं हि समं ब्रह्म तस्माद् ब्रह्मणि ते स्थिताः न प्रहर्षति त्रियं प्राप्य नो द्विजेत्राप्य च प्रियम् स्थिरबुद्धिर्सम्मूढः ब्रह्मविद् ब्रह्मणि स्थितः। हरे कृष्ण। हरे कृष्ण। बाह्यस्पर्शेष्वसक्तात्मा विन्दत्यात्मनि यत्सुखं स ब्रह्मयोगयुक्तात्मा सुखमक्षयमश्नुते। ये हि संस्पर्शजा भोगा दुःखयोनय एव ते आद्यन्तं भवन्तः कौन्तेय न तेषु रमते पुरः। शक्नोति हैव य सोढं प्राक्शरीरविमोक्षणात् कामक्रोधोद्भवं वेगं स युक्तः स सुखी नरः। हरे कृष्ण। ಪಡ್ತನವಾ ವೈ ಹಲೋ ವೈ ವೈ ಯೋಂತೋ ಸುಕೋಂತೋ ವೈ ಪಡ ರಾರಾಮ ತತಾಂತ ಜ್ಯೋತಿರೇವಯಃ ಸ ಯೋಗಿ ಬ್ರಹ್ಮ ನಿರ್ವಾಣಂ ಬ್ರಹ್ಮಭೂತೋऽಧಿಗಚ್ಚತೆ ಲಭಂತೆ ಬ್ರಹ್ಮ ನಿರ್ವಾಣಂ ಋಷಯ ಕ್ಷೀಣ ಕಲ್ಮಷಾಃ ಚಿನ್ನದ್ವೈದಾಯತಾತ್ಮಾನಃ ಸರ್ವಭೂತ ಇತೇ ರತಾಃ ಕಾಮಕ್ರೋಧ ವಿಯುಕ್ತಾನಾಂ ಯತೀನಾಂ ಯತಚೇತಸಾಂ अभितो ब्रह्म निर्वाणं वर्तते विदितात्मानां। हरे कृष्ण। हरे कृष्ण। स्पर्शान् कृत्वा बहिर्बाह्यान् चक्षुश्चैवान्तरे भ्रुवोः प्राणापानौ समौ कृत्वा नासाभ्यन्तरचारिणौ यतेन्द्रियमनो बुद्धिः मुनिर्मोक्षपरायणः विगतेच्छा भयक्रोधो यतदा मुक्त एव सः भोक्तारं यज्ञतपसां सर्वलोकमहेश्वरं सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिमृच्छति। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे कर्मसन्न्यासयोगो नाम पंचमोऽध्यायः। हरे कृष्ण। आज आमकां पंचाध्याय सांगच्याक अवकाश दिलेला आहे। भागवत पुराण धन्यवाद सांगचे इश्ट पावता। हरे कृष्णा। तुमकां मस्त मस्त धन्यवाद माताजी। प्रति एकादशी तुम्ही येताची अशींची एवढी प्रति एकादशी येऊन तुम्ही उत्साह करता म्हणून हांव निमून घेता। भगवत पुराण कोंकणी तर्फे तुम्ही पुराठी म्हाका हांव मनस्पूर्वक वंदन करता। हरे कृष्ण। हरे कृष्ण। हरे कृष्ण। आता आमी संच अध्यायाच्या हे सांगू येताची 1 to 6 रमा भट माताजी, 7 to 12 शांता भट माताजी, 13 to 18 ज्योति भंडारकर, 19 to 24 अर्जुन राव, 25 to 30 आशुतोष राव, 31 to 36 वैभवी नायक, 37 to 42 नमिता नायक माताजी, 43 to 47 लीलावती पै माताजी। हरे कृष्णा। रमा भट माताजी। ओम परमात्मने नमः। अथ षष्ठोऽध्यायः ध्यानयोग। श्री भगवान उवाच अनाश्रित्य कर्मफलं कार्यं कर्म करोति यः स सन्न्यासी च योगी च न निरगिर्न चाक्रिया। यं सन्न्यासमितिर्प्राहुर्योगं तं विद्धि पाण्डव न सन्न्यस्तसङ्कल्पो योगी भवति कश्चन। आरुरुक्षो मुनिर्योगं कर्म कारणमुच्यते योगारूढस्य तस्यैव शमः कारणमुच्यते। यदा इन्द्रियार्थेषु न कर्मस्वनुसज्जते
सर्वसंकल्प संन्यासी योगारूढस्य दोच्यते उद्धरेदात्मनात्मानम् आत्मानं वसादयेत् आत्मेव ह्यात्मनो बन्धुर् आत्मेव रिपुरात्मना बन्धुरात्मा आत्मनस्तस्य येनात्मेवात्मना जितः अनात्मनस्तु शत्रुत्वे वर्तितः आत्मेव शत्रुवत्। हरे कृष्ण। जितात्मनः प्रशान्तस्य परमात्मा समाहितः शीतोष्ण सुखदुःखेषु तथा मानापमानयोः ज्ञानविज्ञानतृप्तात्मा कूटस्थो विजितेन्द्रियः युक्त इत्युच्यते योगी समलोष्टाश्मकाञ्चनः सुरत्मित्रारि उदासीन मध्यस्थद्वेषद्वन्द्वुषु साधुष्वपि च पापेषु समबुद्धिर्विशिष्यते योगी युजित सततम् आत्मानं रहसि स्थितः एकाकी यत चित्तात्मा निराशीर परिग्रह शुचौ देशे प्रतिष्ठाप्य स्थिरमासनमात्मनः नास्ति चित्तं नाति नीचं चैलाजीन कुशोत्तरम् तत्रैकाग्रं मनः कृत्वा यत् जितेन्द्रियक्रियः उपविश्यासने युज्यत् योगमात्मा विशुद्धये। हरे कृष्ण। हरे कृष्ण। समं काय शिरो ग्रीवं धारयन्नचलं स्थिरः सम्प्रेक्ष्य नासिकाग्रं स्वं दिशश्चानवलोकयन् प्रशान्तात्मा विगतभिः ब्रह्मचारी व्रते स्थितः मनः संयम्य मच्चितो युक्त आसीत मत्परः युञ्जनेवं सदात्मानं योगी नियतमानसः शान्तिं निर्वाणपरमां मत्संस्थामधिगच्छति नात्यश्नतस्तु योगोऽस्ति न चैकान्तमनश्नतः न चाति स्वप्नशीलस्य जाग्रतो नैव चार्जुन युक्तहारविहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः यदा विनियतं चित्तम् आत्मनैवावतिष्ठते निःस्पृह सर्वकामेभ्यो युक्त इत्युच्यते तदा। हरे कृष्ण। यथा दीपो निवातस्थो नेङ्गते सोपमा स्मृता योगिनो यतचित्तस्य युञ्जतो योगमात्मनः यत्रो परमते चित्तं निरुद्धं योगसेवया यत्र चैवात्मनात्मानं पश्यन्नात्मनि तुष्यते सुखमात्यन्तिकं यत्तद्बुद्धिग्राह्यमतीन्द्रियम् वेत्ति यत्र न चैवायं स्थितश्चलति तत्त्वतः यल्लब्ध्वा चापरल्लाभं मन्यते नाधिकं ततः यस्मिन् स्थितो न दुःखेन गुरुणापि विचाल्यते तं विद्या दुःखसंयोग वियोगं योगसंज्ञितं स निश्चयेन योक्तव्यो योगो निर्विण्णचेतसा संकल्प प्रभवान् कामान् त्यक्त्वा सर्वान् शेषतः मनसैवेन्द्रियग्रामं विनियम्य समन्ततः शनैः शनैरुपरमेद् बुद्ध्या धृतिगृहीतया आत्मसंस्थं मनः कृत्वा न किञ्चिदपि चिन्तयेत् यतो यतो निश्चरति मनश्चञ्चलमस्थिरं ततस्ततो नियम्येतद् आत्मन्येव वशं नयेत् प्रशान्तमनसं ह्येनं योगिनं सुखमुत्तमम् उपैति शान्तरजसं ब्रह्मभूतमकल्मषम् युञ्जन्नेवं सदात्मानं योगी विगतकल्मषः सुखेन ब्रह्मसंस्पर्शम् अत्यन्तं सुखमश्नुते सर्वभूतस्थमात्मानं सर्वभूतानि चात्मनि ईशते योगयुक्तात्मा सर्वत्र समदर्शनः यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति
तस्याहं न प्रणश्यामि स च मे न प्रणश्यते। हरे कृष्ण। सर्वभूतस्थितं यो मां भजत्येकत्वमास्थितः सर्वथा वर्तमानोऽपि स योगी मयि वर्तते। आत्मौपम्येन सर्वत्र समं पश्यति योऽर्जुन सुखं वा यदि वा दुःखं स योगी परमो मतः। अर्जुन उवाच योऽयं योगस्त्वया प्रोक्तः साम्येन मधुसूदन एतस्याहं न पश्यामि चञ्चलत्वात् स्थितिं स्थिरां। चञ्चलं हि मनः कृष्ण प्रमाथि बलवदृढं तस्याहं निग्रहं मन्ये वायोरिव सुदुष्करम्। श्रीभगवानुवाच असंशयं महाबाहो मनो दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येन च गृह्यते। असंयतात्मना योगः दुष्प्राप इति मे मतिः वश्यात्मना तु यतता शक्यो वाप्तुमुपायतः। हरे कृष्ण। अर्जुन उवाच अयति श्रद्धयोपेतः योगाचलितमानसः अप्राप्य योगसंसिद्धिं कां गतिं कृष्ण गच्छति। कच्छिनो भयविभ्रष्टः छिन्नाभ्रमिव नश्यति अप्रतिष्ठो महाबाहो विमूढो ब्रह्मणपति। एतन्मे संशयं कृष्ण छेतुमर्हस्य शेषतः त्वदन्य संशयस्यास्य चेता न ह्युपपद्यते। श्रीभगवानुवाच पार्थ नैवेह नामुत्र विनाशस्तस्य विद्यते न हि कल्याणकृत् कश्चित् दुर्गतिं तात गच्छति। प्राप्य पुण्यकृतां लोकान् उषित्वा शाश्वती समाः शुचीनां श्रीमतां गेहे योगभ्रष्टो विजायते। अथवा योगिनामेव कुले भवति धीमताम् एतद्धि दुर्लभतरं लोके जन्म यदीदृशम्। हरे कृष्ण। हरे कृष्ण। लीलावती पै माताजी। हरे कृष्ण। नमिता माताजी तुम्ही कंटिन्यू करता वा? हाँ एक मिनिट 43 to 47 हाँ। तत्र तं बुद्धिसंयोगं लभते पौर्वदेहिकं यतते च ततो भूयः संसिद्धौ कुरु नन्दन। पूर्वाभ्यासेन तेनैव ह्रियते ह्यवशोऽपि सः जिज्ञासुरपि योगस्य शब्दब्रह्माति वर्तते। प्रयत्नाद्यतमानस्तु योगी संशुद्ध किल्बिषैः अनेकजन्म संसिद्धः ततो याति परां गतिम्। तपस्विभ्योऽधिको योगी ज्ञानिभ्योऽपि मतोऽधिकः कर्मिभ्यश्चाधिको योगी तस्माद्योगी भवार्जुन। योगिनामपि सर्वेषां मद्गतेनान्तरात्मना श्रद्धावान् भजते यो मां समे युक्ततमो मतः। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे आत्मसंयमयोगो नाम षष्ठोऽध्यायः। हरे कृष्ण। हरे कृष्ण। मस्त मस्त धन्यवाद।
फिफ्थ चैप्टर भजन रमा भट माताजी, शांता भट माताजी, ज्योति भंडारकर माताजी, अर्जुन राव, आशुतोष राव आज ಏನಿದೆ ಅರ್ಜುನ್ ರಾವ್ ಅನ್ನ ಭಜನೆ, ವೈಭವಿ ನಾಯಕ, ನಮಿತಾ ನಾಯಕ, ಲೀಲಾವತಿ ಪೈ ಮಾತಾಜಿ ಏನಿ ಸುತ್ತ ವೈಭವಿ ಭಜನೆ मस्त मस्त धन्यवाद वैभवी. हरिशन वाजीलम्मा तो ती एकादशी अष्टमी अशी नमिता माताजी तुमको मस्त मस्त धन्यवाद. तुम्ही दोघजण चिरडू वाके प्रति एकादशी का तुम्ही ತಂಗಲ್ ಕರನ್ ಸೇವ್ करीत अशी मुखारी तुम्ही सेवा कंटिन्यू करता म्हणून म्हणून घेता. तुम्ही दोघजण चिरडू हरिशन कोण वादित अशी भगवद्गीता. सो मस्त मस्त धन्यवाद तुमका. सो संचिव चॅप्टर वाजिल्यांक प्रत्येक जणांक हांव मनस्पूर्वक हांव धन्यवाद दिता. भगवत पुराण कोंकणी तर्फे राज धन्यवाद. हरे कृष्ण. सो आता मी 7 अध्याय वचपश पुढे थोडं अनाउन्समेंट करता. हरे कृष्ण माताजी, तुम्ही म्यूट असाच. सॉरी. हरे कृष्ण. सो आता मी 7 चॅप्टर वचपशी पुढे हांव अनाउन्समेंट करता. हरे कृष्ण. सो पर सोमार 8:30 टॉपिक आसा मैग्निफिसेंट गॅदरिंग ऑफ मेनी ग्रेट सोल्स म्हणून. स्पीकर आसाची हरग्रेस डॉक्टर नलिनी रुक्मिणी माताजी. सो आमगे हे भगवत प्रवाह सिरीज चलता आसा सोमार, बुधवार आणि शुक्रार. पुराजन हाका जॉइन जावका म्हणून घेता. तशेंच प्रति शनिवार शिला प्रभुपाद लीलामृत चलता आसा 7:30 इंडियन टायमाक. तशें संडे जपा सेशन चलता 5:30 इंडिया टायमाक सकाळी. एक राउंड चांट करता जाल्यार आणि 10 ओपन्स आसा. कोण सांगता की 10 नामपरा सांगता म्हणून जाल्यार शिल्पा हेगडे माताजीक तुम्ही नाव दिवका. तशें नेक्स्ट पांडव निर्जल एकादशी संपूर्ण भगवद्गीता पारायण आसा जून 7 शनिवार येता आसा सेम 5:30 इंडियन टायमाक. कोणा पुरा जॉइन जावंका की आणि कोणा सुजोग सांगता की तांणी 1 to 6 माया नायक माताजीक नाव दिवका. 7 to 12 म्हाका देवी येता. 13 to 18 श्रीमती भारती पै माताजीक दिवका म्हणून बोलून घेता. प्रति सेशन पुढे 5 मिनिट हरे कृष्ण संकीर्तन आसा. 5 मिनिट तुमगेल रागान खंयच्याय रागान तुम्ही ते संगीत. सो हे तुमकां नाव दिवका जाल्यार हरग्रेस जय गौरांगी माताजी हांकां नाव दिवका म्हणून घेता. तशी आमगेल्या मॅरेज ब्युरो आसा ताचे डिटेल्स तुमकां कॉन्टॅक्ट करता म्हणून जाल्यार हरग्रेस प्रजगोपी माताजी आणि हरग्रेस राधिका भाऊ माताजीक नाव दिवका. नेक्स्ट वैष्णव भजन संध्या 29 मे आसा थर्सडे 8:30 ही न्यू कीर्तन म्हणून. सो कोण आमचो पार्टिसिपेट करता की ताणे राजेश्वरी राव माताजीक, रश्मी भट माताजीक आणि गायत्री कामत माताजीक नाव दिवका म्हणून घेता. सो आता 7 अध्याय करून भारती पै माताजीक हँड ओव्हर करता. हरे कृष्ण माताजी. हरे कृष्ण. धन्यवाद माताजी. आता मी मुखार सुना सकळ जनाका अपासपूर्वक स्वागत करता. आयचे भगवद्गीते पारायणाक 7 अध्याय ज्ञान विज्ञान योग सांगू कमगेल सची 1 to 6 श्लोक आश्लता प्रभु माताजी, 7 to 12 विशाखा प्रभु माताजी, 13 to 18 वनिता पै माताजी, 19 to 24 श्लोक श्यामला कामत माताजी, 25 to 30 विद्याकिनी माताजी. हरे कृष्णा. आश्लता प्रभु माताजी स्टार्ट. हरे कृष्ण माताजी. हरे कृष्ण. ओम श्री परमात्मने नमः. श्रीमद् भगवत गीता अथ ज्ञान विज्ञान योग सप्तमोऽध्यायः. श्री भगवानुवाच मय्यासक्त मना पार्थ योगं युञ्जन्मदाश्रय असंशयं समग्रं मां यथा ज्ञास्यसि तच्छृणु. ज्ञानन्तेऽहं सविज्ञानम् इदं वक्ष्याम्यशेषतः यज्ञात्वा नेह भूयोऽन्यज्ञातव्यमवशिष्यते. मनुष्याणां सहस्रेषु कश्चिद्यतति सिद्धये यततामपि सिद्धानां कश्चिन्मां वेत्ति तत्त्वतः. भूमिरापो नलो वायुः खं मनो बुद्धिरेव च अहङ्कार इतीयं मे भिन्ना प्रकृतिरष्टधा. अपरेयमितस्तन्यां प्रकृतिं विद्धि मे परां. जीवभूतां महाभावो यदेदं धार्यते जगत्
एतद्योनीनि भूतानि सर्वाणीत्युपधारय धारय अहं कृत्स्नस्य जगतः प्रभवः प्रलयस्तथा अनेक माताजी अनेक 6th नेवे ओ 6th नेवे ओके 7 to 12 विशाखा ओके हरे कृष्ण मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जय मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव रसोऽहमप्सु कौन्तेय प्रभास्मि शशिसूर्ययो प्रणवः सर्ववेदेषु शब्दखे पौरुषं नृषु पुण्यो गन्धपृथिव्यां च तेजश्चास्मि विभावसौ जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु बीजमां सर्वभूतानां विद्धि पार्थ सनातनं बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहं बलं बलवतां चाहं कामरागविवर्जितं धर्माविरुद्धो भूतेषु कामोऽस्मि भरतर्षभ ये चैव सात्विका भावा राजसास्तामसाश्च ये मत्त एव तान् विद्धि न त्वहं तेषु ते मयि हरे कृष्णा हरे कृष्णा त्रिभिर्गुणमयैर्भावै येभिः सर्वमिदं जगत् मोहितं नाभिजानाति मामेभ्य परमव्ययम् दैवी हेषा गुणमयी मम माया दुरत्यया मामेव ये प्रपद्यन्ते मायामेतां तरन्ति ते न मां दुष्कृतिनो मूढा प्रपद्यन्ते नराधमाः माययापहता ज्ञाना आसुरं भावमाश्रिताः चतुर्विधा भजन्ते मां जना सुकृतिनोऽर्जुन आर्तो जिज्ञासुरर्तार्थी ज्ञानी च भरतर्षभ तेषां ज्ञानी नित्ययुक्त एकभक्तिर्विशिष्यते प्रियो हि ज्ञानिनोत्यर्थम् अहं स च मम प्रियः उदारा सर्व एवैते ज्ञानी त्वात्वैव मे मतम् आस्तितः स हि युक्तात्मा मामेवानुत्तमां गतिम् हरे कृष्णा श्यामला कामत माताजी ಉದಾಹರಣೆ 18 ಹತ್ಕೊದ್ವಾ 19 19 बहूनां ऐकत्वा मेघले ऐकत्वा स्वरू क्लियर बहूनां जन्मनामन्ते ज्ञानावान् मम प्रपद्यते वासुदेव सर्वमिति च महात्मा सुदुर्लभः कामस्तैस्तज्ञानां प्रपद्यन्तेऽन्यदेवताः तं तं नियमम् आस्ताय प्रकृत्या नियता स्वया यो यो यां यां तनुं भक्त श्रद्धया चितुमिच्छति तस्य तस्याचलां श्रद्धा तामेव विदधाम्यहम् सतया श्रद्धया युक्त तस्याराधन मीहते लभते च ततः कामान् मय्येव विहितान् अन्तवत्तु फलं तेषा तद्भवत्सल्म्यमेधसां देवान्मेव यजो यान्ति मद्भक्ता यान्ति मामपि अव्यक्तं व्यक्तिमापन्नं मनस्यन्ते मामबुद्धयाः परं भावमजानन्तो ममाम्यव्यममुत्तमम् नाहं प्रकाश सर्वस्वत योगमाया समावृतं मूढोऽयं नाभिजानाति लोको मामव्ययम्
वेदाहं समतीतानि वर्तमानानि च अर्जुन भविष्याणि च भूतानि मां तु वेद न कश्चन इच्छाद्वेषसमुत्मेन द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तपः जल्दी की म्हणमेल 24 जाव का जला म्हणता हरे कृष्ण हरे कृष्ण मत कई तुगुन सांग 28 तुगुन वा वय 28 तुगुन सांग हरे कृष्ण 25 to 30 विद्या विद्या माताजी 25 to 27 चांगला 28 तुगुन करे सॉरी येषां त्वन्तगतं पापं जनानां पुण्यकर्मणां ते द्वन्द्वमोह निर्मुक्ता भजन्ते मां दृढव्रताः जरामरणमोक्षाय मामाश्रित्य यत्तन्ति ये ते ब्रह्म तद्विदुः कृत्स्नम् आध्यात्मं कर्म चाखिलम् साधिभूताधिदैवं मां साधियज्ञं च ये विदुः प्रयाणकालेऽपि च मां ते विधिर्युक्तचेतसः ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानविज्ञानयोगो नाम सप्तमोऽध्यायः श्रीकृष्णार्पणमस्तु हरे कृष्ण अनंत ಧನ್ಯವಾದ ಸಕ್ಕರ್ ಜನ ಬಾರಿ ಚಂದ ಕೊಂಡು ಡಿಸೈಡ್ केला आश्लता प्रभु माताजी विशाखा प्रभु माताजी वनिता प्रभु माताजी श्यामला कामत माताजी ने विद्या माताजी नಮಗೆ रेग्युलर रिसाइटर्स पूरा जनाने प्रति एकादशी नशी सेव दीपमण विनंती करता सॉरी विद्या माताजी हरे कृष्ण आता अध्याय अक्षर परब्रह्म योग संघ सची माया अरविंद मल्य माताजी ने तांगे टीम हरे कृष्ण माताजी हरे कृष्ण अट्टा अध्याय अक्षर ब्रह्म योग पठन करू कहते असती 1 to 9 गुरुराज राव प्रभुजी आणि 10 to 18 सुमित्रा महाले माताजी 19 to 28 हांव सांगते असा हरे कृष्ण ओवर टू गुरुराज राव प्रभुजी हरे कृष्ण अक्षर ब्रह्म योग भगवत प्राप्ति अर्जुन उवाच किं तत् किं च पुरुषोत्तम अधिभूतं च किं प्रोक्त्या मदिदैवं किमुच्यते अधियज्ञ कथं स्तोत्रः देहान्मसूदनः प्रयाणकाले च कथं ज्ञेयोऽसि नियता अक्षर ब्रह्म परम स्वभावो ध्यात्मा मुच्यते भूत भावोद्भव करो विसर्गः कर्म संहितः अधिभूताक्षरो भावः पुरुषाश्च दैवतम् अधियज्ञो हमे वात्रा देहे देहभृतां वरः अंतकाले च मा वेवा स्मरान्युतकलेवरं च प्रयाति समद्भावं याति नास्त्रस्य संशयः यं यं वापि स्मरेन् भावं त्यजन्ते कलेवरं तमुतैति कौन्तेय सदा तद्भावितः तस्मात् सर्वेषु कालेषु ममानुस्मर युध्य च मय्यार्पित मनोबुद्धिर्मा मे वैश्यस्य संशयः अभ्यासयोगयुक्तेन चेतसा नन्यगामिनीं परमं पुरुषं दिव्यं याति पार्था नुचिन्तयेन् कविपुराणानुशासितारम् अनोरणीयं यां स मनुस्मरेद्यः सर्वस्य धात्वारमचिन्त्य रूपम् आदित्यवर्णं तमसः परस्तः हरे कृष्ण
प्रयाणकाले मनसा चलेन भक्त्या योगलेन चैव भ्रुवोर्मध्ये प्राणवेश सुमित्रा माताजी नेट प्रॉब्लेम झालाय विदन्ति यद्यतयो ब्रह्मचर्यं चरन्ति तत्ते परं संग्रहेण प्रवक्ष्ये सर्वद्वाराणि संयम्य मनोहृदि निरुद्य मूर्ध्यायात्मन प्राणम् अस्थितो योगधारणा ओमित्येकाक्षरं ब्रह्म व्याहरन् मामनुस्मरन् यः प्रयाति त्यजन् देहं स याति परमान्तिम् अनन्येत सततं यो मां स्मरति ह्यहं पार्थ नित्ययुक्तस्य योगिनः मामुपेत्य पुनर्जन्म दुःखालयमशाश्वतम् नाप्नुवन्ति महात्मानः संसिद्धिं परमां गता। हरे कृष्णा। ब्रह्मा भुवान लोकाः अर्जुन सहस्रयुगपर्यन्तम् अहर्यद्ब्रह्मणो विदुः रात्रिं युगसहस्रान्ताम् देहोरात्रयो जन्मः अव्यक्ताद्व्यक्तय सर्वाः प्रभवन्त्यः रागमे रात्र्यागमे प्रलीयन्ते तत्रैव व्यक्तसंज्ञके। हरे कृष्णा। प्रोग्राम भूतग्रामस एवायं भूत्वा भूत्वा प्रलीयते रात्यागमे वशः पार्थ प्रभवत्यः रागमे परस्मातु भावोऽन्यो अव्यक्तो व्यक्तस्तात्मनः यः स सर्वेषु भूतेषु नश्यत्सु न विनश्यति अव्यक्तोऽक्षर इत्युक्तः तमाहुः परमां गतिं यं प्राप्य न निर्वर्तन्ते तद्धाम परमं मम पुरुष स पर पार्थ भक्त्या लभ्यस्वनन्यया यस्यान्तस्तानि भूतानि येन सर्वमिदं ततं यत्र काले त्वनावृत्तिम् आवृत्तिं चैव योगिनः प्रयाता यान्ति तं कालं वक्ष्यामि भरतर्षभ अग्निर्ज्योतिरः शुक्लः षण्मासा उत्तरायणम् तत्र प्रयाता गच्छन्ति ब्रह्मविदो जनाः धूमो रात्रिस्तथा कृष्णः षण्मासा दक्षिणायनम् तत्र चान्द्रमसं ज्योतिष् योगी प्राप्य निर्वर्तन्ते शुक्लकृष्णे गति हेत्ये जगत शाश्वते मते एकया यात्यनावर्तिम् अन्यया वर्तते पुनः नैते स्मृति
पार्थ जानन् योगी मुह्यति कश्चन तस्मात् सर्वेषु कालेषु योगयुक्तो भवार्जुन वेदेषु यज्ञेषु तपस्सु चैव दानेषु यत् पुण्यफलं प्रदिष्टम् अत्येति सर्वमिदं विदित्वा योगी परं स्थानमुपैति चाद्यम् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे अक्षरब्रह्मयोगो नाम अष्टमोऽध्यायः। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। हरे कृष्णा। आज सुमित्रा महाले माताजी आणि गुरुराजराव प्रभूजी बारी लायक पण म्हणले ज्याला नेटवर्क इश्यू जानो स्वल्प कष्ट जाले गावांत पुरा जोर पावस येते असा ज्याला तांका मेगेल धन्यवाद कष्ट ज्याला बी त्यांनी कंटिन्यू केलेलेक आणि अवकाश दिलेलेक भागवत पुराण कोंकणी टीमाक मेगेले अनंत अनंत धन्यवाद। हरे कृष्णा। ಹರೇ ಕೃಷ್ಣ ಅನಂತ ಅನಂತ ಧನ್ಯವಾದ ಮಾತಾಜಿ ಅಶಿ ಪ್ರತಿ ಏಕಾದಶಿ ಒಂದು ಮಿಸಾವ ದೀಪ ಮುಂದೆ ನಮ್ಗೆ ಅತ್ತ ಸಕ್ಕಡ ಜನ ಬಾರಿ ಚಂದ ಕೊಟ್ಟು ಸೈಡ್ केलेलं सर मस्त धन्यवाद। आता मी मुखार सोव्या 9वा अध्याय राज्य विद्या राज्य गृह योग संघ कामेलोटसची शैला प्रभू माताची ने तांगेलटर टीम। हरे कृष्ण माताजी। हरे कृष्णा। आज 9वा चॅप्टर राजविद्या राजगुह्य योग या चॅप्टर पठन करू येता सती स्मिता नायक माताजी 1 to 6 हाव 7 to 11 श्लोक सहना पै माताजी 12 आणि 13 श्लोक स्फूर्ती पै माताजी 14th आणि 15th श्लोक वर्षा नायक माताजी 16th तुलेन 21st गणक शिवांश नायक 22nd आणि 23rd श्लोक आश्विजा कामत 24th तुलेन 26 ईशान किणी 27th आणि 28th राधा नायक 29th तुलेन 34 श्लोक तणक सांगताती। स्मिता नायक माताजी तुम्ही स्टार्ट करीत। हरे कृष्णा सगळ्यांके। ओम श्री परमात्मने नमः। अथ नवमोऽध्यायः राजविद्या राजगुह्य योग। श्री भगवानुवाच इदं तु ते गुह्यतमं प्रवक्ष्याम्यनुसूयवे ज्ञानं विज्ञानसहितं यज्ञात्वा मोक्षसे शुभात्। राजविद्या राजगुह्यं पवित्रमिदम् उत्तमं प्रत्यक्षावगमं धर्म्यं सुसुखं कर्तुमव्ययम्। अश्रद्धधानाः पुरुषा सधर्मस्यास्य परन्तप अप्राप्य मां निवर्तन्ते मृत्युसंसारवर्त्मनि। मयां ततमिदं सर्वं जगद्व्यक्तमूर्तिना मत्थानि सर्वभूतानि न चाहं तेष्वस्थितः न च मस्तानि भूतानि पश्य मे योगमैश्वरं भूतभृन्न च भूतस्थो ममात्मा भूतभावनः। यथा आकाशस्थितो नित्यं वायुः सर्वत्र गो महान् तथा सर्वाणि भूतानि मस्तानीत्युपधारय। हरे कृष्ण। हरे कृष्ण। सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिकां कल्पक्षये पुनस्तानि कल्पादौ विसृजाम्यहम्। प्रकृतिं स्वामवष्टभ्य विसृजामि पुनः पुनः भूतग्राममिमं कृत्स्नम् अवश्यं प्रकृतेर्वशात्। न च मामितानि कर्माणि निबध्नन्ति धनञ्जय उदासीनवदासीनम् असक्तं तेषु कर्मसु मयाध्यक्षेण प्रकृतिः सूयते सचराचरम्। हेतुनानेन कौन्तेय जगद्विपरिवर्तते अवजानन्ति मां मूढाः मानुषीं तनुमाश्रितं परं भावमजानन्तः मम भूतमहेश्वरम्। हरे कृष्ण। हरे कृष्णा। मोगाशामोगकर्माणः मोगज्ञानाविचेतसः
राक्षसीमासुरीं चैव प्रकृतं मोहिनी श्रिताः महात्मना स्तुता मा पात दैवी प्रकृतिं श्रिताः भजन्त्य मनसः ज्ञानावता भूतादिमव्ययम्। हरे कृष्णा। पूर्तिया हरे कृष्ण। सततं कीर्तयन्तो मां यतन्तश्च दृढव्रताः प्रमथन्तश्च मां भक्त्या नित्ययुक्ता उपासते ज्ञानेन यज्ञेन चाप्यन्ते यजन्तो माम् उपासते एकत्वेन प्रकत्वेन बहुधा विश्वतोमुखम्। हरे कृष्णा। हरे कृष्णा। अहं क्रतुरहं यज्ञ स्वदाहमहमौषधं मन्त्रोऽहमहमेवाज्यम् अहमग्निरहं हुतं पिताहमस्य जगतो माता धाता पितामहः वेद्यं पवित्रमोङ्कार ऋक्सामा यजुरेव च गतिर्भर्ता प्रभुः साक्षी निवासा शरणं सुहृत् प्रभव प्रलय स्थानं निदानं बीजमव्ययम् तपाम्यहमहं वर्षं निगृह्णाम्युत्सृजामि च अमृतं चैव मृत्युश्च सदसश्चाहमर्जुन त्रैविद्या मां सोमपापो पूतपापा यज्ञैरिष्ट्वा सद्गतिं प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकम् अश्नन्ति दिव्यान् दिवि देव भोगान् ते तुं भुक्त्वा स्वर्गलोकं विशालं क्षीणे पुण्ये मर्त्यलोकं विशन्ति एवं त्रयी धर्ममनुप्रसन्ना गतागतं कामकामा लभन्ते। हरे कृष्ण। हरे कृष्ण। अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्यभियुक्तानां योगक्षेमं वहाम्यहम्। येऽप्यन्यदेवता भक्ता यजन्ते श्रद्धयान्विताः तेऽपि मानेव कौन्तेय यजन्त्य विधिपूर्वकम्। हरे कृष्ण। आश्विजा सर्वयज्ञानं भोक्ता च प्रभुरेव च न तु नामम् अभिजानन्ति तत्त्विना तश्चिवन्ति ते यान्ति देवव्रता देवान् पितॄन् यान्ति पितृव्रताः भूतानि यान्ति भूतेज्याः यान्ति मद्यजिनोऽपि माम् पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छति तदहं भक्त्युपहृतम् अस्नामि प्रयतात्मनः। हरे कृष्ण। यत्करोषि यदश्नासि यज्जुहोषि ददासि यत्तपस्यासि कौन्तेय तत्कुरुष्व मदर्पणम् शुभ फलैरेवं मोक्षसे कर्मबन्धनैः संन्यासयोगयुक्तात्मा विमुक्तो मामुपैष्यसि। हरे कृष्णा। हरे कृष्णा। समोऽहं सर्वभूतेषु न मे द्वेषोऽस्ति न प्रियः
ये भजन्ति तु मां भक्त्या मयि ते तेषु चाप्यहम् अपि चेत्सु दुराचारः भजते मामनन्यभाक् साधुरेव समन्तव्य सम्यक् वमसितो हि सः क्षिप्रं भवति धर्मात्मा शश्वशान्तिं निगच्छति कौन्तेय प्रतिजानीहि न मे भक्तः प्रणश्यति माहि पार्थव्यपाश्रित्य येऽपि स्युः पापयोनयः स्त्रियो वैशास्तथा शूद्राः तेऽपि यान्ति परां गतिम् किं पुनर्ब्राह्मणाः पुण्याः भक्ताः राजर्षयस्तथा अनित्यमसुखं लोकम् इमं प्राप्यं भजस्व मां मन्मना भव मद्भक्तः मद्याजी मां नमस्कुरु मामे वैशसि युक्तेवम् आत्मानं मत्परायणः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे राजविद्यराजगुह्ययोगो नाम नवमोऽध्यायः। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्ण। हरे कृष्णा पुराजन चंदुकोन सांगला स्मिता नायक माताजी, सहना पै माताजी, वर्षा नायक माताजी, राधा नायक माताजी आणि चरडुव स्फूर्ती पै आणि शिवांश आणि ईशान आणि नवेचे आश्विजा चंदुकोन सांगला पुराजनानं चंदुकोन सांगला पुराजनाक मस्त मस्त धन्यवाद। तशीची आज गीता पारायणांतू आमका नवमाध्याय दिवन गीता पारायणांत आमका एक अवकाश दिलेला का भागवत पुराण कोंकणीचे परिवाराचे पूरा जनाक हांव हृदयपूर्वक धन्यवाद सांगता। हरे कृष्णा अनंतानंत धन्यवाद माताजी। मस्त खुशी दिसता, मस्त नवे नवे चेडू आपण घेऊन येता सच तांगल पेरेंट्स सांगे मस्त धन्यवाद। तशीच एनकरेज करून चेडूवाले ग्रुप करेत तुम्ही मस्त खुशी दिसता, मस्त धन्यवाद माताजी। तशी मुखार सेवा दिवपावण हांव निमून घेता। हरे कृष्ण। आता दांचे अध्याय विभूती योग सांगू कामगेलो सची हरग्रेस जय गौरांगी माताजी तांगेल टीम। हरे कृष्ण माताजी। हरे कृष्णा भारती पै माताजी तुम सगळ्यांक धन्यवाद। आयसे दांचे आमगेल चॅप्टराचे रिसाइटर्स आसाची 1 to 4 प्रेमा पै माताजी, 5 to 8 शोभा नायक माताजी, मागीर 9 to 15 गीता नायक माताजी, श्रुति नायक 16 and 17, हीरा कामत माताजी 18 to 21, गंगा कुडवा माताजी 22 to 25, अन्नपूर्णा पै माताजी 26 to 30, शेखर करांजे प्रभुजी 31 to 34, हांव 35 to 38 म्हणटा, 39 to 42 अनुपमा नायक माताजी सगळ्यांक स्वागत आसा। आता आम्ही प्रारंभ करताची 1 to 4 प्रेमा पै माताजी एबसेंट, सो हांव म्हणटस हरे कृष्णा। हरे कृष्णा। ओम नमो भगवते वासुदेवाय। ओम अथ दशमोऽध्यायः विभूतियोगः। श्रीभगवानुवाच भूय एव महाबाहो शृणु मे परमं वचः यत्तेऽहं प्रीयमाणाय वक्ष्यामि हितकाम्यया। न मे विदुः सुरगणाः प्रभवं न महर्षयः अहमादिर्हि देवानां महर्षीणां च सर्वशः। यो मामजमनादिं च वेत्ति लोकमहेश्वरम् असम्मूढसमर्थेषु सर्वपापे प्रमुच्यते। बुद्धिर्ज्ञानमसम्मोहः क्षमा सत्यं दमः शमः सुखं दुःखं भवो भावो भयं च अभयमेव च। हरे कृष्णा। हरे कृष्णा। अहिंसा समता तुष्टि तपोदानं यशो
यशः भवन्ति भावभूतानां मत्त एव पृथग्विदाः। महर्षयः सप्त पूर्वे चत्वारो मनवस्तपा मद्भावमानसा जाता येषां लोक इमा प्रजाः। एतां विभूतिं योगं च मम यो वेत्ति तत्त्वतः सोऽविकम्पेन योगेन यज्यते नात्र संशयः। अहं सर्वस्य प्रभवो मत्तः सर्वः प्रवर्तते इति मत्वा भजन्ते मां बुधा भावसमन्विताः। हरे कृष्णा। हरे कृष्णा। मच्चित्ता मद्गत प्राणा बोधयन्तः परस्परं कथयन्तश्च मां नित्य तुष्यन्ति च रमन्ति च तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं येन उपयान्ति ते तेषामेवानुकम्पार्थम् अहम् अज्ञानजं तमः नाशयाम्यात्मभावस्थो ज्ञानदीपेन भास्वता। अर्जुन उवाच परं ब्रह्म परं धाम पवित्रं परमं भवान् पुरुषं शाश्वतं दिव्यम् आदिदेवमजं विभुम् आहुस्तां ऋषयः सर्वे देवर्षि नारदस्तथा हसितो देवलो व्यासः स्वयं चैव ब्रवीषि सर्वमेतत् श्रुतुं मन्ये यन्मां वदसि केशव न हि ते भगवन् व्यक्तिं विदुर्देवा न दानवाः स्वयमेवात्मनात्मानं वेदत् त्वं पुरुषोत्तम भूतभावन भूतेश देवदेव जगत्पते। हरे कृष्ण। हरे कृष्ण। वक्तुर्महर्षिशेषेण दिव्या ह्यात्मविभूतयः याभिर्विभूतिर्भलोकानि मां त्वं व्याप्य तिष्ठसि कथं विद्यामहं योगिस्त्वां सदा परिचिन्तयन् केषु केषु च भावेषु चिन्तोऽसि भगवन्मया। हरे कृष्ण। हरे कृष्ण। विस्तरेणात्मनो योगं विभूतिं च जनार्दन भूयः कथय तृप्तिर्हि शृणोतो नास्ति मे मृतम्। श्रीभगवान् उवाच अन्तं ते कथयिष्यामि दिव्या ह्यात्मविभूतयः प्रधान्यतः कुरु श्रेष्ठ नास्त्यं तो विस्तरस्य मे अहमात्मा गुडाकेश सर्वभूताशयस्थितः अहं मादिश्च मध्यं च भूतानाम् अन्त एव च आदित्यानाम् अहं विष्णुः ज्योतिषां रविरंशुमान् मरीचिर्मरुत्तामस्मि नक्षत्राणाम् अहं शशि। हरे कृष्ण। हरे कृष्ण। ಗಂಗಾ ಮಾತಾಜಿ, ಗಂಗಾ ಕೊಡುವ ಜಾಯಿನ್ ನೀವೇ. ಹರೇ ಕೃಷ್ಣ. ಹೀರಾ ಮಾತಾಜಿ ಮುಖರ್ಸಿತಾವೆ. पंच माताजी हांव सांगता. 22 कावे माताजी मुखार तुकावे 22 वेदानां वेदानां सांगता. हरे कृष्ण. वेदानां सामवेदोऽस्मि देवानाम् अस्मि वासवः इन्द्रियाणां मनश्चास्मि भूतानाम् अस्मि चेतना रुद्राणां शङ्करश्चास्मि वित्तेषो यक्ष रक्षसां वसूनां पावकश्चास्मि मेरुशिखरि नामहम् पुरोदसाञ्च मुख्यं मां विद्धि पार्थ बृहस्पतिं
सेनानीनामहं स्कन्दस् सरसामस्मि सागरः महर्षीणां भृगुरहं गिरामस्मि शरं यज्ञानां जपयज्ञोऽस्मि स्थावराणां हिमालयः। हरे कृष्ण। हरे कृष्ण। अश्वत्थ सर्ववृक्षाणां देवर्षीणां च नारदः गन्धर्वाणां चित्ररथः सिद्धानां कपिलो मुनिः उच्चैश्रवसमश्वानां विद्धि माममृतोद्भवम् ऐरावतं गजेन्द्राणां नराणां च नराधिपम् आयुधानामहं वज्रं धेनूनामस्मि कामधुक् प्रजनश्चास्मि कन्दर्प सर्पाणामस्मि वासुकिः अनन्तश्चास्मि नागानां वरुणो यादसामहम् पितॄणार्मया वाचास्मि यमः संयमतामहम् प्रह्लादश्चास्मि दैत्यानां कालः कलयतामहम् मृगाणां च मृगेन्द्रोऽहम् वैनतेयश्च पक्षिणाम्। हरे कृष्ण। हरे कृष्ण। पवतामस्मि रामः शस्त्रभृतामहं यशाणां मकरश्चास्मि स्रोतसाम् अस्मि जाह्नवी सर्गाणामादिरन्तश्च मध्यं चैवाहमग्न अध्यात्मविद्यानां वाद प्रवदतामहम् अक्षराणामकारोऽस्मि द्वन्द्वः सामासिकस्य च अहम् एवाक्षयः कालो धाताहं विश्वतो मुखः मृत्युः सर्वहरश्चाहम् उद्भवश्च भविष्यताम् कृति श्रीर्वाक्च नारीणां स्मृतिर्मेधा धृतिः क्षमा। हरे कृष्णा। हरे कृष्णा। बृहस्साम तथा साम्नां गायत्री छन्दसामहं मासानां मार्गशीर्षोऽहं ऋतूनां कुसुमाकरः द्यूतं चलयतामस्मि तेजस्तेजस्विनामहं जयोऽस्मि व्यवसायोऽस्मि सत्त्वं सत्त्ववतामहं वृष्णीनां वासुदेवोऽस्मि पाण्डवानां धनञ्जयः मुनीनाम् अप्यहं व्यासः कवीनाम् उशना कविः दण्डो दमयतामस्मि नीतिरस्मि जिगीषताम् मौनं चैवास्मि गुह्यानां ज्ञानं ज्ञानवतामहम्। हरे कृष्णा। यच्चापि सर्वभूतानां बीजं तदहमर्जुन न तदस्ति नायस्यात् मया भूतं चराचरम् नातोऽसि मम दिव्यानां विभूतीनां परन्तप एष दुद्देशतः प्रोक्तो विभूते विस्तरो मया यद्यद्विभूतिमस्सत्त्वं श्रीमदुतीर्थमेव वा तत्तदेवा गच्छन्तं मम तेजोंससम्भवम् अथवा भुवनेतेन किं जातेन तवार्जुन विष्टभ्यामिदं कृत्स्नम् एकांशेन शितो जगत्। ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे विभूतियोगो नाम दशमोऽध्यायः। हरे कृष्णा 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 हरे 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 राम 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 हरे हरे। हरे कृष्णा। हरे कृष्णा. ಪೂರ್ವಜನ ಶ್ಲೋಕ ಸಂಗಿಲಾಂಕ ಸಕ್ಕಳಾಂಕೆ ಮಸ್ತ್ ಮಸ್ತ್ ಧನ್ಯವಾದ. ಶ್ರದ್ಧೇನ ಚಂದకు ಟೈಮರ್ ಜಾಯಿನ್ दावनो प्रीतीन भक्तीन मिळलेलं असतं. तुम पूर्ण जनाके स्वागत असतं. धन्यवाद असतं. केदना अशी येव कमेंट निमगून घेता. तशीच शोभा नाईक माताजी, गीता नाईक माताजी, श्रुती नाईक माताजी, हीरा कामत माताजी, गंगा कुडवा माताजी मस्त बिझी असती जाल्यार जॉईन जाल्ल्यांची, अन्नपूर्णा पै माताजी, शेखर करांजे प्रभुजी आणि अनुपमा नाईक माताजी सगळ्यांके मस्त धन्यवाद. हरे कृष्णा. आणि भागवत पुराण कोंकणीक आमके अवकाश दिलेल्याक भारती पै माताजी, विद्या पै माताजी आणि माया नाईक माताजी सगळ्यांके मस्त धन्यवाद. हरे कृष्णा. ओव्हर टू यू भारती पै माताजी. ಹರೇ ಕೃಷ್ಣ. ಅನಂತಾನಂತ ಧನ್ಯವಾದ ಮಾತಾಜಿ. ಪ್ರತಿ ಏಕಾದಶಿ ಶ್ರೀ ಸೇವಾ ಕಮ್ಮಿ ಮುಂಗೆತ್ತ ಸಕ್ಕದ ನಮ್ಮ ಬಾರಿ ಚಂದ ಕೊಂಡ ಸೈಡ್ಗೆಲ್ಲ ಮಸ್ತ್ ಧನ್ಯವಾದ. ಹರೇ ಕೃಷ್ಣ.
ಅತ ಇಕ್ರ ಅಧ್ಯಾಯ ವಿಶ್ವರೂಪ ಸಂದರ್ಶನ ಯೋಗ ಸಮೂಹ ಕಾಂಬೆಲುಂಡ ಸಚ್ಚಿ 1 to 6 श्लोक दिव्या देसाई माताजी, 7 to 12 श्लोक पूनम कामत माताजी ताने आज अवेलेबल नाची कोणाक चान्स मिळणे दिला ताने सांगू बेता. 13 to 18 श्लोक शिल्पा शणै माताजी, 19 to 24 दिव्या माताजी, 25 to 30 श्लोक पूर्णिमा कृष्णमूर्ति माताजी, 31 to 36 रजनी पै माताजी, 37 to 42 घनश्यामा, 43 to 48 श्लोक प्रज्ञा वागले माताजी, 49 to 55 स्वाति शनि माताजी. हरे कृष्णा. दिव्या देसाई माताजी तुम्ही स्टार्ट करा. हरे कृष्णा. श्री ओम श्री परमात्मने नमः. एकादशोऽध्यायः विश्वरूप संदर्शन योगः. अर्जुन उवाच मदनुग्रहाय परमं गुह्यमध्यात्मसंहितं यत्त्वयोक्तं वचस्तेन मोहोऽयं विगतो मम. भवाप्ययौ हि भूतानां श्रुतौ विस्तरशो मया त्वतः कमलपत्राक्ष महात्म्यमपि चाव्ययम्. एवमेतत् यथा तत्त्वम् आत्मानं परमेश्वर द्रष्टुमिच्छामि ते रूपम् ऐश्वर्यं पुरुषोत्तम. मन्यसे यदि तच्चक्यं मया द्रष्टुमिति प्रभो योगेश्वरः तथो मे त्वं दर्शयात्मनमव्ययम्. श्रीभगवानुवाच पश्य मे पार्थरूपाणि शतशोऽथ सहस्रशः नानाविधानि दिव्यानि नानावर्णाकृतीनि च. पश्यादित्यानि वसूनरुद्रान् अश्विनौ मरुतस्तथा बहून्यदृष्टु पूर्वाणि पश्चाश्चर्याणि भारत. हरे कृष्ण माताजी. हरे कृष्णा. हरे कृष्णा. माताजी तुम्ही कंटिन्यू करता शिवाय 12 श्लोक पासून. पश्चादित्यानि इहे कस्तं जगत्कृष्णं पश्चाद्य सचराचरं मम देहे गुडाकेश यच्चान्य द्रष्टुमिच्छसि. न तु मां शक्यसे द्रष्टुम् अनेनैव स्वचक्षुषा दिव्यं ददामि ते चक्षुः पश्य मे योगमैश्वरम्. संजय उवाच मुक्त्वा तथो राजन् महायोगेश्वरो हरिः दर्शयामास पार्थाय परमं रूपमैश्वरम्. अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम् अनेकदिव्याभरणं दिव्यानेकोद्यथायुधः दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनं सर्वाश्चर्यमयं देवम् अनन्तं विश्वतोमुखम्. दिवि सूर्यसहस्रस्य भवेद्विद्युगपदुत्थिता यदि बाहा सदृशी सा स्यात् भासस्तस्य महात्मनः. हरे कृष्ण माताजी. हरे कृष्ण. तत्रैकस्तं जगत्कृत्स्नं प्रविभक्तम् अनेकदा अपश्यद देवदेवस्य शरीरे पाण्डवस्तदा ततः स विस्मयाविष्टो पृष्ठरोमा धनञ्जयः प्रणम्य शिरसा देवं कृताञ्जलिरभाषत. अर्जुन उवाच पश्यामि देवंस्तव देवदेहे सर्वांस्तथा भूतविशेषसङ्गान् ब्रह्माणमीशां कमलासनस्थं ऋषींश्च सर्वान् उरगांश्च दिव्यान् अनेकबाहूदरवक्त्रनेत्रं पश्यामि त्वां सर्वतोऽनन्तरूपम् नान्तं न मध्यं न पुनस्तवादिं पश्यामि विश्वेश्वर विश्वरूप. किरीटिनं गदिनं चक्रिणं च तेजोराशिं सर्वतो दीप्तिमन्तम् पश्यामि त्वां दूरनिरीक्ष्यं समन्तात्
दीप्तानलार्कद्युतिम् अप्रमेयम् त्वमक्षरं परमं वेदितव्यम् त्वमस्य विश्वस्य परं निधानम् त्वमव्यय शाश्वत धर्मगोप्ता सनातनस्त्वं पुरुषो मतो मे। हरे कृष्णा। हरे कृष्णा। दिव्या माताजी कोणाका चान्स मिळणार तिला सचवा 19 to 24 श्लोक सांगू का? कोणी इंटरेस्टेड असतं तर सांगताच बा. हरे कृष्ण. माया माताजी तुम्ही सांगताच बा. 19 to 24 आहे. हरे कृष्ण. अनादिमध्यान्तमनन्तवीर्यम् अनन्तबाहुं शशिशूर्यनेत्रं पश्यामि त्वां दीप्तहुताशवक्त्रं स्वतेजसा विश्वमिदं तपन्तं द्यावा पृथिव्योरिदमन्तरं हि व्याप्तं त्वयैकेन दिशश्च सर्वाः दृष्ट्वाद्भुतं रूपमुग्रं तवेदं लोकत्रयं प्रव्यथितं महात्मन् अमीहि त्वां सुरसङ्घा विशन्ति केचिद्भीता प्राञ्जलयो गृह्णन्ति स्वस्तीत्युक्त्वा महर्षिसिद्धसङ्घाः स्तुवन्ति त्वां स्तुतिभिः पुष्कलाभिः रुद्रादित्या वसवो ये च साध्याः विश्वेश्विनौ मरुतश्चोष्मपाश्चः गन्धर्वयक्षासुरसिद्धसङ्घाः वीक्षन्ते त्वां विस्मिताश्चैव सर्वे रूपं महत्ते बहुवक्त्रनेत्रं महाबाहो बहुबाहुरुपादं बहूदरं बहुदंष्ट्राकलारं दृष्ट्वा लोका प्रव्यथितास्तथाहम् नभस्पृशं दीप्तमनेकवर्णं व्याताननं दीप्तविशालनेत्रं दृष्ट्वा हि त्वां प्रव्यथितान्तरात्मा धृतिं न विन्दामि शमं च विष्णो। हरे कृष्ण. हरे कृष्ण. दष्ट्राकरालानि च ते मुखानि दृष्ट्वैव कालानलसन्निभानि दिशो न जाने न लभे च शर्मा प्रसीद देवेश जगन्निवास अमी च त्वां धृतराष्ट्रस्य पुत्राः सर्वे सहैवावनिपालसङ्घैः भीष्मो द्रोणः सूतपुत्रस्तथासौ सहास्मदीयैरपि योधमुख्यैः वक्त्राणि ते त्वरमाणविशन्ति दंष्ट्राकरालानि भयानकानि केचिद्विलग्ना दशनान्तरेषु सन्दृश्यन्ते चूर्णितैरुत्तमाङ्गैः यथा नदीनां बहवोऽम्बुवेगाः मुखा द्रवन्ति तथा तवामि नरलोकवीरा विशन्ति वक्त्राण्यभिविज्वलन्ति यथा प्रदीप्तं ज्वलनं पतंगा विशन्ति नाशाय समृद्धवेगाः तथैव नाशाय विशन्ति लोकाः तवापि वक्त्राणि समृद्धवेगाः लेलिह्यसे ग्रसमानः समन्तात् लोकान् समग्रान् वदनैर्ज्वलद्भिः तेजोभिरापूर्य जगत्समग्रं भासस्तमोग्राः प्रतपन्ति विष्णो। हरे कृष्णा. हरे कृष्णा. आख्याहि मे को भवानुग्ररूपो नमस्तुते देववर प्रसीद
विज्ञातुमिच्छामि भवन्तमाद्यं न हि प्रजानामि तव प्रवृत्तिम्। श्रीभगवान् उवाच कालोऽस्मि लोकक्षयकृत् प्रवृद्धो लोकान् समाहर्तुमिह प्रवृत्तः। ऋतेऽपि त्वां न भविष्यन्ति सर्वे एव स्थिता प्रत्येनिकेषु योधाः। तस्मात् त्वमुत्तिष्ठ यशो लभस्व जित्वा शत्रून् भुङ्क्ष्व राज्यं समृद्धम्। मयैवैते निहता पूर्वमेव निमित्तमात्रं भव सव्यसाचिन्। द्रोणं च भीष्मं च जयद्रथं च कर्णं तथान्यानपि योधवीरान् मया हतांस्त्वं जहिमा व्यतिष्ठा युत्यस्व जेतासि रणे सपत्तान्। सञ्जय उवाच एतच्छ्रुत्वा वचनं केशवस्य कृताञ्जलिर्विपवामान किरीटी। नमस्कृत्य भूय एवाह कृष्णं सगद्गदं भीत प्रणम्य। अर्जुन उवाच स्थाने ऋषिकेश तव प्रकीर्त्या जगत्प्रहिष्यात्यनुरज्यते च। रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्गाः। हरे कृष्ण। हरे कृष्ण। कस्माच्च तेन न मेरन्महात्मान् गरीयसे ब्रह्मणोऽप्यादिकर्त्रे अनन्तदेवेश जगन्निवास त्वमक्षरं सदसत् तत्परं यत् त्वमादिदेवः पुरुषः पुराण त्वमस्य विश्वस्य परं निधानं वेदासि वेद्यं च परं च धाम त्वया ततं विश्वमनन्तरूप। वायुर्यमोऽग्निर्वरुणश्च शाङ्क प्रजापतिस्त्वं प्रपितामहश्च नमो नमस्ते सहस्रकृत्वः पुनश्च भूयोऽपि नमो नमस्ते। नमः पुरस्तादथ पृष्ठतस्ते नमोऽस्तु ते सर्वत एव सर्व अनन्तवीर्यामितविक्रमस्त्वं सर्वसमाप्नोषि ततोऽसि सर्व सखेति मत्वा प्रसभं यदुक्तं हे कृष्ण हे यादव हे सखेति अजानता मानं तवेदं मया प्रमादात् परेण वापि यच्चावहासार्तनमस्कृतोऽसि विहारशाय्यासनः भोजनेषु एको तवाप्यच्युत तत्समक्षं तत् क्षामये त्वामहं प्रमेयम्। हरे कृष्ण। हरे कृष्ण। हरे कृष्ण। पीतासि लोकस्य चराचरस्य त्वमस्य पूज्यश्च गुरुर्गरीयान् न त्वत्समोऽस्य अभ्यधिककुतोऽन्यो लोकात्रयेऽप्य अप्रतिम प्रभाव। तस्मात् प्रणम्य प्रणिधाय कायं प्रसादये त्वम् अहम् ईशमाद् इद्यं पितेव पुत्रस्य सखेव सख्यु प्रियः प्रियाया हर्षिदेव देवसोढुम् अदृष्टपूर्वं हृषितोऽस्मि दृष्ट्वा भयेन च प्रव्यथितं मनो मे तद्देव मे दर्शय देवरूपं प्रसीद देवेश जगन्निवास। किरीटिनं गदिनं चक्रहस्तम् इच्छामि त्वां द्रष्टुमा अहं तथैव
तेनैव रूपेण चतुर्भुजेन सहस्रबाहो भव विश्वमूर्ते। श्रीभगवानुवाच मया प्रसन्नेन तवार्जुनेदं रूपं परं दर्शितम् आत्मयोगात्। तेजोमयं विश्वमनन्तम् आद्यं यन्मे यन्मे त्वदन्येन न द्रष्टपूर्वाम्। न वेदयज्ञाध्ययनेर्न दानैर्न च क्रियाभिर्न तपोभिरुग्रैः। एवं रूप सख्याहं नृलोके द्रष्टुं त्वदन्येन कुरु प्रवीरा। हरे कृष्णा। हरे कृष्णा। मा ते व्यथा मा च विमूढभावो दृष्ट्वा रूपं घोरम् ईदृन्ममेदं व्यपेतभिः प्रीतमनाः पुनस्त्वं तदेव मे रूपम् इदं प्रपश्य। सञ्जय उवाच इति अर्जुनं वासुदेवस्तथोक्त्वा स्वकं रूपं दर्शयाम् आस भूयः आश्वासयाम् आस च भीतम् एनं भूत्वा पुनः सौम्य वपुर्महात्मा। अर्जुन उवाच दृष्ट्वेदं मानुषं रूपं तव सौम्यं जनार्दन इदानीम् अस्मि संवृत्तः सचेताः प्रकृतिं गतः। श्रीभगवानुवाच सुदुर्दर्शम् इदं रूपं दृष्टावान् असि यन्मम देवापि अस्य रूपस्य नित्यं दर्शनकाङ्क्षिणः। नाहं वेदैर्न तपसा न दानेन च न चेज्जया शक्य एवं विधो द्रष्टुं दृष्टवान् असि मां यथा भक्त्या त्व अनन्यया शक्य अहम् एवं विधोऽर्जुन ज्ञातुं द्रष्टुं च तत्त्वेन प्रवेष्टुं च परन्तप मत्कर्म कृन्मत्परमो मद्भक्तः सङ्गवर्जितः निर्वैरः सर्वभूतेषु यः स माम् एति पाण्डव। इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे विश्वरूपदर्शनयोगो नाम एकादशोऽध्यायः। हरे कृष्ण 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 हरे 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 राम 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 हरे हरे। हरे कृष्ण। ಹರೇ ಕೃಷ್ಣ. ಹಂಗೆ ಸಕ್ಕಡ್ ರೆಗ್ಯುಲರ್ ರಿಸೈಟರ್ಸ್ ಅನಂತ ಧನ್ಯವಾದ. ಸಕ್ಕಡ್ ಜನ ಭಾರಿ ಚಂದ ರಿಸೈಟ್ केला. दिव्या देसाई माताजी 2 स्लॉट रिसाइट केले. मस्त धन्यवाद माताजी. शिशिराणी माताजी भारी चंद रिसाइट केला. माया नायक माताजी मस्त 11 अध्याय म्हणाली खुशी जाता ऐकूच्या 11 अध्याय मस्त एक खुशी दिसता ऐकताना ओटू रिसाइट करच्या मस्त लायचले. मस्त धन्यवाद. तशीची पूर्णिमा कृष्णमूर्ती माताजी रजनीबाई माताजी आणि प्रति एकादशी येताची खुशीने पार्टिसिपेट करतोस मस्त धन्यवाद माताजी. तशीची भक्त गणेश श्यामा यांच्याकडे प्रति एकादशी नवे कोण सांग कसं दिसता मस्त खुशी दिसतं माताजी. अशी एनकरेज करायचं टाकतो. तशीच प्रज्ञा वाघ माताजी प्रति एकादशी शिकून सांगता तुम्ही मस्त खुशी दिसतात. बिझी शेड्यूल आहे मस्त धन्यवाद माताजी. तशी स्वाती शणे माताजी आणि आमगेल्या प्रति एकादशी रेग्युलर रिसाइटर मस्त धन्यवाद माताजी. अशी मुखार सावदी म्हणून घेता. आता 12 अध्याय ಕೂಡ आम्ही आज आमगे लुटासची जपा टॉकाक हरग्रेस विनोदवाणी माताजी आमगे विद्याबाई माताजी. हरे कृष्ण माताजी दंडवत प्रणाम. सकड भक्त वृंदाल तर्फे नाम तुमका हृदयपूर्वक स्वागत करता. आम्ही सकड मस्त अंतसची म्हणा खुशी रसाची तुमगेला ऐकूचाक जपाटाक. हरे कृष्ण. हरे कृष्ण. माके सावदिಲ್ಲ म्हण हांव करतस म्हाका कसले योगीत ना जपाटाका ಬಗ್ಗೆ उलोवचाक जरा थोड्यांची कसं की उलोवचाक हांव प्रयत्न करता. कसले चुकी जरा म्हाका माफ कराची. कृष्ण पृष्ठाय पुत्रेशमते भक्तिवेदांत स्वामी नमस्ते सरस्वती देवी गौरवाणी प्रसादी विशेष शून्यवती सरस्वती दर्शनालयन विष्णु पृष्ठाय स्वामी नमस्ते गौरसेवा सुदानविदितं नियम महावतने कृष्ण भगवती कृष्ण कृष्ण चैतन्य नाम देव विष्णु चैतन्य प्रभु नित्यानंद श्री द्वैत गदाधर शिवासादि भक्त. हरे कृष्ण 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 हरे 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 राम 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 हरे कृष्ण. आम्ही 2 वर्ष देखून ऐकत असायची जपा टॉक ಬಗ್ಗೆ मस्त ऐकलीच आम्ही. जप करका प्रति दिवस जप करका तागे नाव घेऊ का कृष्णाने हरी नाम घेऊ का तो ध्यानातले कसं जेता घेतलंय कसं जेता घेतान कस अपराध करच्यानच प्रत्येक आम्ही ऐकत असायची.
प्रत्येक सेशन म्हळ्यार म्हयन्याक 2 पटी जपा टॉकांतू. बट आमी तेंची हांवें मस्त अपराध करता जप करता म्हगेलें मनान एक कॉन्सन्ट्रेशन ना. बट ताजे वगेर सांगच्या म्हाका अर्हत ना म्हणलें जरी म्हाका एक दिला एक सेवा सो त्या निमित्त हांवें हें घेतलं असं. सो आतां जपा टॉका उलयतना आज आमी पळया की कृष्णाला पादश्रय घेतल्यार कसं जाता म्हणून जपा टॉकांतू. हांव एक श्लोकाक एक हें केलां फर्स्ट तांचे 10th कॅन्टो 14 चॅप्टरांत 58 श्लोका. समाश्रिताये पदपल्लवप्लवं महत्पदं पुण्ययशो मुरारे भवान् बुधिर्वत्स पदं परं पदं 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 यद् विपदां न तेषाम्. कसं सांगला म्हळ्यार विश्वा व्यक्ती जावन आशिल्लो म्हळ्यार संपूर्ण विश्वाची व्यक्ती जावन आशिल्लो तागेले आश्रय घेतल्यार म्हळ्यार मुरा राक्षसाक वैरी जालोलो वैरी जावन आशिल्लो ताका मुरा राक्षसाक मारले निमित्त कृष्णाक मुरारी म्हूण आमी आपयताचे. कृष्णा मस्त नांव तातूंत तागेलें एक नांव मुरारी म्हूण. ते भगवंताले मुरारीले कृष्णाले अगर पादकमला कोण आश्रय घेताच की तांकां ह्या भवसागर इतलो आराम मेरी इझील पार करूं म्हळ्यार कशें म्हळ्यार एक सन वस्त्राले पांयाचे ताणें हेज्जी दवरल्यार त्या हेज्जान तूं सन प्लेसान तूं कितलो उद्दा भरता ते म्हळ्यार तितलें इझी जावन आमी तें भवसागर पार करूं येता म्हणून सांगला. कसनी विपद नाशी कसनी आमकां भौतीक क्लेश नाशी ते आमगेर वैकुंठ आमी पावयेता म्हणून सांगला. तशें जे श्रीधर स्वामी प्रकार कसं म्हळ्यार तांणी सांगला सारांशाचो पदकमल कृष्णाने पल्लव म्हणून सांगला. कसं म्हळ्यार पल्लव म्हळ्यार चिगूर म्हळ्यार कृष्णाल पायो एकदम सॉफ्ट जावन असके मृदू जावन असके. सनातन गोस्वामी तांगेल प्रकार कृष्णाल पादकमल कशें म्हळ्यार पादकमल परिशुद्ध भक्तांगेले पुराजनाल इच्छिते पुरयसितके इवन ते कृष्णाले पादकमलाक व्हडड नारद मुनी समेत तांणी आश्रय घेतला ताचे. तशेंच वृंदावनाचे कृष्णाले आमी ते विमोह लिलांतू ब्रह्मान कृष्णाले गोपांक आणि तांगेले गायक पुरातांनी म्हळ्यार तांकां डाऊट कृष्ण भगवान देव वै की नाही की म्हणून तांकां हें करच्याक संशय येवच्याक संशय येता तांकां. सो तेन्ना वै की नाही पळोवच्या म्हणून तांणी ते पुराजन तांणी चोरचेस. बट कृष्णान तांणी कसं म्हळ्यार वपास पूरा सेम इतलेंची ते गायकी वासुकी गोपबालाक तो पूरा तो हें जाता एक्सपांड जाता. तशी तागेले पादकमल न्ही ते कृष्णान वैरीचे तांकां इतलो मोग येता म्हळ्यार सो तांणी तांगेले ते वपास तांणी हें करतना तांगेले आनंद माग तांगेले तेंचे चेडूं म्हाका मस्त मोगशी चड मोग येता तांकां ते वसनाक की तांगेले चेडूं म्हाका पळयता तांणी मोग करता. तशींच ते कृष्णाल वैरी इतलो मोग येता पुराजनाक तागेले पादाश्रय घेतल्यार आमगेले प्रत्येक कसं म्हळ्यार कसं क्लेश असकी कसं हें असकी पुरा नाश जाता. तशी कृष्णाले पदकमला वैरी तेची सांगची कशी म्हळ्यार कृष्णान कालिया नागार वैरी ताणें हें केलें नर्तन केलें तागेले हेडे वैरी. कालिया नागाल कशें आशिल्लें हेड म्हळ्यार तें सॉफ्ट जावन आशिल्लें स्लिपरी जावन आशिल्लें आनी वेट जावन आशिल्लें. तें ताणें नांचून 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 कृष्णान ते कालिया नागा वैरी तागेले विश पुरा काळी केली. तशींच हांव सांगू येताच अशें म्हळ्यार तेंच कृष्णान पादकमल म्हळ्यार आमी सांगचे हरिनाम आमी आमगे जिबेन सांगचे. आमगे जीब कशी आसा वेट आसा सॉफ्ट आसा आनी स्लिपरी आसा. तशींच आमी सदांय कृष्णा नाम काडल्यार सदांय जप केल्यार कृष्णाने तशींच एवरी डे सदां सोण अशी प्रतिनित्य जप केल्यार आमगेले कृष्णान आमगेले जिबेन नांचून आमगेले कसन अनर्थ आसा ते पुरा काडता. आमगेले जिबेन आमकां बरे हरिनाम मात्र येवका दुसरे कसनय येवचे नचे. आमी कसं उलयताची आमी कसं हें करता ते पुरा अनर्थ तो दूर करता. तशींच आमगेले जिबेन बरी कृष्ण प्रसाद आनी आमी हरिनाम सांगता म्हणून हांव हें सांगता आसा. सो हरिनाम सांगल्यार इतलो आमगेले कसन मनांत क्लेश आमकां कसन दुख्ख की ते खंडीत दूर जाता. बट आमी ताजे वेरी दृढ जावन आसका आज करचें फाय करून अशें न्ही कंटिन्युअस आमी हरिनाम घेता रवका म्हण हांव सांगता आसा. सो आमी आमगेले प्रतिपटी सांगताची आमगेले हाजे वेळार एकादशी पारायणा वेळार
की मस्त ग्रुप असाची जॉईन जेयाची हरिनाम संघाची चांटिंग कराची सो करता असाची बऱ्याच जण हांवूय करता बट ते मन याना कॉन्सन्ट्रेशन याना जरी होडना सोडूनच जा ते जीप आम्ही सांगताची आमकां इतलो खुशी जाता की आमगे दुसरें आमकां खंयचे टेस्ट दिसना आमकां खंयचनी नक्षी हरिनाम येता तुम्ही कंटिन्यू पळयाची एक 2 राउंड 3 राउंड कराची राउंड केल्या नंतर एक 5 मिनिट तुमगे तोंडना तोपास हरिनाम येता नाका म्हण जाल्यार हरे कृष्ण येता सो तशींची आम्ही दिननित्य हरिनाम आमगे जप केल्यार आमगेला मन अनर्थ कसं नसं भरला मस्त भरला आमगेला अनर्थ कसं म्हणटाची एक कायलींचू हे जातना कसं मुळा लागल्यारी गश्टून त्या जिवत तशींच आम्ही सांगताची हरिनाम सांगल्यारी आमगे हृदयात तशी कल्मश की क्लेश की कोणाल्या बग्या असूय की ते पूर्ण खंडित दूर जाता म्हणून हांव सांगता सो ह्या जपट टॉकांत हांव इतलें सांगच्या प्रयत्न करता आशिल्ली की कसं म्हळ्यार कृष्णा नांव कशी कालिया वयर तांता गेलपा पांय दवरून कशी नाचून विश खाली की तशींची तो आमगेल जिबे वयर आम्ही हरिनाम सांगल्यारी तागेल तो आमगेल जिबेर नांतकय आम्ही हरिनाम सांगल्या तशींची आमगेल अंत आशिल्लें मन आशिल्लें क्लेश की कसं असूये भाव की प्रत्येक तो दूर करता म्हणून हांव सांगताची म्हगेली हेजे पाठोपाठ करायचा हरे कृष्णा हरे कृष्णा अनंत अनंत धन्यवाद माताजी मस्त खुशी दिसल्या ऐकतना आज नवे विषय अर्थ करून घेतले तुम्ही कृष्णाला पादक मला म्हळ्यार ते एक देवा नावच म्हळ्यार हरिनाम म्हणून सांगले ताजे एक आश्रय घेतल्यार आम्ही हे भवसागर करून भायर येता मस्त मस्त धन्यवाद माताजी एक्चुअली तुमकां हरग्रीस विनोदवाणी माताजी म्हणून सांगचे की कष्टाची म्हाका विद्या माताजी विद्या म्हणून सांगून मस्त बरसता करून फ्रेंड आमी क्लोज आशिल्ली ती तांगेले एक स्पिरिच्युअल जर्नी आम्ही पळयला तांणी आमकां सगळे जणांक एक तांगेले ते डेडिकेशन तांगेले ते डिसिप्लिन आम्ही पळयला सगळे जण एक इन्स्पिरेशन तांणी मस्त धन्यवाद हरे कृष्ण आता जपाचे महत्व ऐकनीचे आम्ही आता एक राउंड हरे कृष्ण महामंत्र आम्ही चॅन्ट करें आमगे लोटसाची आजी स्वाती कामत माताजी हरे कृष्ण माताजी हरे कृष्ण सगळ्यांकय हे कीर्तन सेवा दिल्ल्याक मस्त मस्त धन्यवाद सकट तांगे चांटिंग बीट्स आवट रेडी आसा म्हण लेखता स्टार्ट करूया एक राउंड जप जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्तवृंद हरे कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम राम हरे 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 कृष्ण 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 हरे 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 राम राम हरे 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 कृष्ण कृष्ण हरे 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 राम कृष्ण हरे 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 राम राम हरे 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 कृष्ण कृष्ण हरे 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 राम राम हरे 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 कृष्ण कृष्ण हरे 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 राम राम हरे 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 कृष्ण कृष्ण हरे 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 राम राम हरे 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 कृष्ण कृष्ण हरे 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 राम राम हरे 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 कृष्ण कृष्ण हरे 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 राम राम हरे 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 कृष्ण कृष्ण हरे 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 राम राम हरे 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 कृष्ण कृष्ण हरे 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 राम राम हरे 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 कृष्ण कृष्ण हरे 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 राम राम हरे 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 कृष्ण कृष्ण हरे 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 राम राम हरे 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 कृष्ण कृष्ण हरे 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 राम राम हरे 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 कृष्ण कृष्ण हरे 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 राम राम हरे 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 कृष्ण कृष्ण हरे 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 राम राम हरे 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 कृष्ण कृष्ण हरे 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 राम हरे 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 कृष्ण कृष्ण हरे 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 राम राम हरे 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 कृष्ण कृष्ण हरे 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 राम राम हरे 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 कृष्ण कृष्ण हरे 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 राम राम हरे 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 कृष्ण कृष्ण हरे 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 राम राम हरे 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 कृष्ण कृष्ण हरे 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 राम राम हरे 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 कृष्ण कृष्ण हरे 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 राम राम हरे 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 कृष्ण कृष्ण हरे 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 राम राम हरे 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 कृष्ण कृष्ण हरे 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 राम राम हरे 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 कृष्ण कृष्ण हरे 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 राम राम हरे हरे
हरे कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम राम हरे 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 कृष्ण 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 हरे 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 राम राम हरे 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 कृष्ण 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 हरे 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 राम राम हरे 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 कृष्ण कृष्ण हरे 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 राम राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण कृष्ण हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण कृष्ण हरे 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 राम हरे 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 कृष्ण कृष्ण हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण कृष्ण हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण कृष्ण हरे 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 राम हरे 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 कृष्ण कृष्ण हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण कृष्ण हरे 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 राम हरे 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 कृष्ण कृष्ण हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण कृष्ण हरे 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 राम हरे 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 कृष्ण कृष्ण हरे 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 राम हरे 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 कृष्ण कृष्ण हरे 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 राम हरे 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 कृष्ण कृष्ण हरे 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 राम हरे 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 कृष्ण कृष्ण हरे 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 राम हरे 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 कृष्ण कृष्ण हरे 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 राम हरे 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 कृष्ण कृष्ण हरे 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 राम हरे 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 कृष्ण कृष्ण हरे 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 राम हरे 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 कृष्ण कृष्ण हरे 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 राम हरे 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 कृष्ण कृष्ण हरे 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 राम हरे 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 कृष्ण कृष्ण हरे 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 राम हरे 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 कृष्ण कृष्ण हरे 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 राम हरे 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 कृष्ण कृष्ण हरे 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 राम हरे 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 कृष्ण कृष्ण हरे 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 राम हरे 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 कृष्ण कृष्ण हरे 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 राम हरे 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 कृष्ण कृष्ण हरे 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 राम हरे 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 कृष्ण कृष्ण हरे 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 राम हरे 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 कृष्ण कृष्ण हरे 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 राम हरे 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 कृष्ण कृष्ण हरे हरे
हरे राम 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 हरे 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 कृष्ण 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 हरे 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 राम राम हरे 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 कृष्ण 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 हरे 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 राम राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे हरे जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्तवृंद कोटि वैष्णव की जय श्रील प्रभुपाद की जय हे एकादशी पर्व कालारी एक राउंड जप करता दिलेला मस्त मस्त धन्यवाद तुमका हरे कृष्ण माताजी हरे कृष्ण अनंत अनंत धन्यवाद माताजी धन्यवाद प्रणाम मस्त खुशी झाल्या तुम्ही आमच्या भगवद्गीते पारायण एक दिव्य वातावरण सृष्टी केलं मस्त धन्यवाद श्रीमुखारी सार्वजनिक आता हरे कृष्ण ಮತ್ತು 12 ಅಧ್ಯಾಯ ಭಕ್ತಿಯೋಗ ಸಂಘ ಕಂಗೆಲು ಉಟ್ಟಸಿ 1 to 6 ಶ್ಲೋಕ ಕರ್ಣಿಕಾ ಭಟ್ 7 to 13 ಶ್ಲೋಕ ವೈಷ್ಣವಿ ಭಟ್ ಮಾತಾಜಿ 14 to 20 ಶ್ಲೋಕ आशा इंदे हरे कृष्णा कनिका स्टार्ट करेंगे ओम नमो भगवते वासुदेवाय श्री परमात्मने नमः श्रीमद् भगवद गीतासु द्वादशोऽध्यायः भक्तियोगः अर्जुन उवाच एवं सततयुक्ताये भक्तास्त्वां पर्युपासते ये चाप्यक्षरमव्यक्तम् तेषां के योगवित्तमाः श्री भगवानुवाच मय्यावेशमनो ये मां नित्ययुक्त उपासते श्रद्धया परयोपेतास् ते मे युक्ततमा मताः ये त्वाक्षरम् अनिर्देश्यम् अव्यक्तं पर्युपासते सर्वत्र गमचिन्त्यं च कूटस्थम् अचलं ध्रुवम् सन्नियम्येन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखम् देहवाग्भिरवाप्यते ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्परः अनन्येनैव योगेन मां ध्यायन्त उपासते हरे कृष्ण तेषाम् अहं समुद्धर्ता मृत्यु संसारसागरात् भवामि न चिरात् पार्थ मय्यावेशितचेतसाम् मय्य एव मन आधत्स्व मयि बुद्धिं निवेशय निवशिष्यसि मय्येव अत ऊर्ध्वं न संशयः अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय अभ्यासेऽप्यसमर्थोऽसि मत्कर्म परमो भव मदर्थम् अपि कर्माणि कुर्वन् सिद्धिम् अवाप्स्यसि अतैतदप्यशक्तोऽसि कर्तुं मद्योगमाश्रितः सर्वकर्मफलत्यागं तथा कुरु यतात्मवान्
श्रेयो हि ज्ञानमभ्यासात् ज्ञानाध्यानं विशिष्यते ध्यानात् कर्मफलत्यागात् शान्तिरनन्तरम् अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहङ्कारः समदुःखसुखक्षमी। हरे कृष्ण। हरे कृष्ण। सन्तुष्टः सततं योगी यतात्मा दृढनिश्चयः मय्यर्पितमनो बुद्धिर्यो मद्भक्तः स मे प्रियः यस्मान्नो द्विजते लोको लोकान्नो द्विजते च यः हर्षामर्षभयोद्वेगैर्मुक्तो यः स च मे प्रियः अनपेक्षशुचिर्दक्ष उदासीनो गतव्यतः सर्वारम्भपरित्यागी यो मद्भक्तः स मे प्रियः यो न हृष्यति न द्वेष्टि न शोचति न काङ्क्षति शुभाशुभपरित्यागी भक्तिमान् यः स मे प्रियः शत्रौ च मित्रे च तथा मानापमानयोः शीतोष्णसुखदुःखेषु समसङ्गविवर्जितः तुल्यनिन्दास्तुतिर्मौनी सन्तुष्टो येन केनचित् अनिकेतस्थिरमतिर्भक्तिमान् मे प्रियो नरः ये तु धर्मामृतमिदं यदोक्तं पर्युपासते श्रद्दधाना मत्परमा भक्तास्तेतीव मे प्रियाः। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे भक्तियोगो नाम द्वादशोऽध्यायः। ॐ श्रीकृष्णार्पणमस्तु। हरे कृष्णा. भारती मातेची ಬಹುಶಃ इंटरनेट यांच्या दिसता 12 अध्याय मिळाले. भक्तियोग मिळाले. कनिका भट, वैष्णवी भट तशीची आशा हेगडे माताजी सगळ्यांक मस्त मस्त धन्यवाद सांगता. अशीच तुम्ही केन्नाय तुमगे सेवा दिवका म्हणून हांव रिक्वेस्ट करता माताजी. कनिका भट चिरडू केन्नाय सांग नासतना तुका येता अशी मुखार येवका चिरडा तुम्ही. मस्त मस्त धन्यवाद सगळ्यांक. हरी बोल. आता मी 13 अध्यायावरच्या क्षेत्रज्ञ विभाग योग पंचायत सूची 1 to 7 सुषमा शणे माताजी, 8 to 14 पूजा वेटेकर माताजी, 15 to 21 डॉक्टर कामाक्षी माताजी, 22 to 28 धन्य आचार्य, 29 to 34 अचला आचार्य. ओवर टू यू सुषमा माताजी. हरे कृष्ण. हरे कृष्ण. ओम श्री परमात्मने नमः. श्रीमद्भगवद्गीता अथ त्रयोदशोऽध्यायः. श्रीभगवानुवाच इदं शरीरं कौन्तेय क्षेत्रमित्यभिधीयते एतद्यो वेत्ति तं प्राहुः क्षेत्रज्ञ इति तद्विदः. क्षेत्रज्ञै चापि मां विद्धि सर्वक्षेत्रेषु भारत. क्षेत्रज्ञोर्ज्ञानं ततज्ज्ञानं मतं मम. तत्क्षेत्रं यच्च यादृक् यद्विकारी यतश्च यत् स च यो यत्प्रभावश्च तत्समासेन मे शृणु. ऋषिभिर्बहुधा गीतैः छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपदैश्चैव हेतुमद्भिर्विनिश्चितैः. महाभूतान्यहङ्कारो बुद्धिरव्यक्तमेव च इन्द्रियाणि दशैकञ्च पञ्चचेन्द्रियगोचराः.
खरी म्हटल्या मुंबई मात्र दुःखं मेडिटेशन नव्हे तुकांग खरी म्हणले मुंबईचं पण तश्चेतना धृतिः ये तच्छेत्रं समासेन सविकारमुदाहृतम् अमानित्वमदम्भित्वम् अहिंसा क्षान्तिरार्जवम् आचार्योपासनं शौचं स्थैर्यमात्मविनिग्रहः। हरे कृष्ण। रस पूजा माताजी। हरे कृष्ण। इन्द्रियार्थेषु वैराग्यम् अनहङ्कार एव च जन्म मृत्यु जरा व्याधि दुःखादोषानुदर्शनम् असक्तिरनविष्वङ्गः पुत्रदारागृहादिषु नित्यं च समचित्तत्वम् इष्टानिष्टोपपत्तिषु मयि चानन्ययोगेन भक्तिरव्यभिचारिणी विविक्तादेश सवित्वम् अरातिर्जानसंसदि अध्यात्मज्ञान नित्यत्वं तत्त्वज्ञानार्थदर्शनम् एतज्ज्ञानम् इति प्रोक्तं ज्ञानं यदतोऽन्यथा ज्ञेयं यत्तत् प्रवक्ष्यामि यज्ञात्वं मृतम् अश्नुते अनादिमत्परं ब्रह्म न सत्तन्नासदुच्यते सर्वत्र प्रणिपातं तत् सर्वतोक्षिशिरोमुखं सर्वतः श्रुतिमल्लोके सर्वम् आवृत्य तिष्ठति। हरे कृष्ण। कामाक्षी माताजी। हरे कृष्ण। हरे कृष्ण। हरे कृष्ण। सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितम् असक्तं सर्वभृच्चैव निर्गुणं गुणभोक्तृ च बहिरन्तश्च भूतानाम् अचरं चरमेव च सूक्ष्मत्वात् तदविज्ञेयं दूरस्थं चान्तिके च तत् अविभक्तं च भूतेषु विभक्तामिव च स्थितं भूतभर्त्र च तज्ज्ञेयं ग्रसिष्णु प्रभविष्णु च ज्योतिषामपि तज्ज्योतिस्तमसा परमुच्यते ज्ञानं ज्ञेयं ज्ञानगम्यं हृदि सर्वस्य विष्ठितम् इति क्षेत्रं तथा ज्ञानं ज्ञेयं चोक्तं समासतः मद्भक्त एतद्विज्ञाय मद्भावायोपपद्यते प्रकृतिं पुरुषं चैव विद्यानादि उभावपि विकारांश गुणांश्चैव विद्धि प्रकृतिसम्भवान् कार्यकारणकर्तृत्वे हेतुप्रकृतिरुच्यते पुरुषः सुखदुःखानां भोक्तृत्वे हेतुरुच्यते। हरे कृष्ण। हरे कृष्ण। पुरुषः प्रकृतिस्थो हि भुङ्क्ते प्रकृतिजान् गुणान् कारणं गुणसङ्गोऽस्य सदसद्यो निजन्मसु उपद्रष्टानुमन्ता च भर्ता भोक्ता महेश्वरः परमात्मेति चाप्युक्तो देहेऽस्मिन् पुरुषः परः य एवं वेत्ति पुरुषं प्रकृतिं च गुणैः सह सर्वथा वर्तमानोऽपि न स भूयोऽभिजायते ध्यानेनात्मनि पश्यन्ति केचिदात्मानमात्मना अन्ये साङ्ख्येन योगेन कर्मयोगेन चापरे अन्ये त्वेवमजानन्तः श्रुत्वान्येभ्य उपासते तेऽपि चातितरन्त्येव मृत्युं श्रुतिपरायणाः यावत् सञ्जायते किञ्चित्
सत्त्वं स्थावरजङ्गमं क्षेत्रक्षेत्रज्ञसंयोगात् तद्विद्धि भरतर्षभ समं सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरं विनश्यत् स विनश्यन्तं यः पश्यति स पश्यति। हरे कृष्ण। अचलाचार्य। प्रकृत्यैव च कर्माणि क्रियमाणानि सर्वशः यः पश्यति तथात्मानम् अकर्तारं स पश्यति। यथा भूतपृथग्भाव मेघस्तमनुपश्यति तत एव च विस्तारं ब्रह्म सम्पद्यते तदा अनादित्वा निर्गुणत्वा त्वरमात्मायमव्ययः। शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते तथा सर्वगतं सूक्ष्मदाकाशं नोपलिप्यते सर्वत्रावस्थितो देहे तथात्मानोपलिप्यते यथा प्रकाशयत्येकः कृत्स्नं लोकमिमं रविः क्षेत्रं क्षेत्री तथा कृत्स्नं प्रकाशयति भारत क्षेत्रक्षेत्रज्ञयोरेवम् अन्तरं ज्ञानचक्षुषा भूतप्रकृतिमोक्षं च ये विदुर्यान्ति ते परम्। ओम तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे क्षेत्रक्षेत्रज्ञविभागयोगो नाम त्रयोदशोऽध्यायः। श्रीकृष्णार्पणमस्तु। हरे कृष्णा. सगळ्यांनी भारी चंपन सुषमा शणे माताजी मस्त मस्त धन्यवाद अशी करणाऱ्यांना तुम्ही सहादेव कामना रिक्वेस्ट करता तशीची पूजा वेटेकर माताजी मस्त मस्त धन्यवाद माताजी अशी तुम्ही केन्ना येवका तुमगेले सहादेव कामना रिक्वेस्ट करता डॉक्टर कामाक्षी माताजी तुमकां मस्त धन्यवाद माताजी भारी चंपन म्हणत असं अनंत अनंत धन्यवाद अशीची चिरडो धन्य आचार्य आणि अचल आचार्य चुक्कन तिलेताची तुम्ही केन्ना अशी म्हणू का चिरडो आणो मस्त मस्त धन्यवाद भागवत पुराण तुमका मस्त मस्त धन्यवाद दिता हरे बोल. हरे कृष्णा. आता 14 अध्याय गुणत्रय विभाग योग पंचायत सचिव राजेश्वरी राव माताजी ಅಂತ ಹೇಳ್ತೀನಿ. ओवर टू माताजी. हरे कृष्ण. हरे कृष्णा. भागवत पुराण गुंकणीचे इचे भगवद्गीता संपूर्ण भगवद्गीता पारायण अंतो 14 अध्याय गुणत्रय विभाग योग संगोयत सचमी कसुरगढ़ सुकोनो 1 तो 5 ताई श्रीमती गीता अर्शने माताजी 6 तो 10 ताई श्रीमती प्रतिभा पै माताजी 1 तो 15 ताई श्लोक श्रीमती अनुपमा शणै माताजी 16 तो 20 ताई भक्त रतन शणै 21 तो 25 ताई श्रीमती ज्योतिपै माताजी आणि लास्टात 2 श्लोकाव सांगता असं. हरे कृष्णा. गीता माताजी तुम्ही स्टार्ट करूयात. ओम श्री परमात्मने नमः. अथ चतुर्दशोऽध्यायः गुणत्रय विभागयोगः. श्री भगवानुवाच परं भूयः प्रवक्ष्यामि ज्ञानानां ज्ञानमुत्तमं यत् ज्ञात्वा मुनयः सर्वे परां सिद्धिमितो गताः इदं ज्ञानमुपाश्रित्य मम साधर्म्यमागताः सर्गेऽपि नोपजायन्ते प्रलये न व्यथन्ति च मम योनिर्महद्ब्रह्म तस्मिन् गर्भं दधाम्यहं सम्भवः सर्वभूतानां ततो भवति भारत
सर्वयोनिषु कौन्तेय मूर्तयः सम्भवन्ति याः तासां ब्रह्म महद्योनिः अहं बीजप्रदः पिता सत्वं रजस्तम इति गुणाः प्रकृतिसम्भवाः निबध्नन्ति महाबाहो देहे देहिनमव्ययम्। हरे कृष्ण। तत्र सत्त्वं निर्मलत्वात् प्रकाशकमनामयम् सुखसङ्गेन बध्नाति ज्ञानसङ्गेन चानघ रजोरागात्मकं विद्धि तृष्णासङ्गसमुद्भवम् तन्निबध्नाति कौन्तेय कर्मसङ्गेन देहिनम् तमस्त्वज्ञानजं विद्धि मोहनं सर्वदेहिनां प्रमादालस्य निद्राभिः तन्निबध्नाति भारत सत्वं सुखे सञ्जयति रजः कर्मणि भारत ज्ञानमावृत्य तु तमः प्रमादे सञ्जयत्युत रजस्तमश्चाभिभूय सत्वं भवति भारत रजः सत्वं तमश्चैव तमः सत्वं रजस्तथा। हरे कृष्णा। सर्वद्वारेषु देहेऽस्मिन् प्रकाश उपजायते ज्ञानं यदा तदा विद्यात् विवृद्धं सत्त्वमित्युत लोभः प्रवृत्तिरारम्भः कर्मणामशमस्पृहा रजस्येतानि जायन्ते विवृद्धे भरतर्षभ अप्रकाशो प्रवृत्तिश्च प्रमादो मोह एव च तमस्येतानि जायन्ते विवृद्धे कुरु नन्दन यदा सत्त्वे प्रवृद्धे तु प्रलयं याति देहभृत् तदोत्तमविदां लोकान् अमलान् प्रतिपद्यते रजसि प्रलयं गत्वा कर्मसङ्गिषु जायते तथा प्रलीनस्तमसि मूढयोनिषु जायते। हरे कृष्ण। कर्मण सुकृतस्याहुः सात्विकं निर्मलं फलं रजसस्तु फलं दुःखम् अज्ञानं तमसः फलम् सत्त्वात् सञ्जायते ज्ञानं रजसो लोभ एव च प्रमादमोहौ तमसः भवतो ज्ञानमेव च ऊर्ध्वं गच्छन्ति सत्त्वस्तः मध्ये तिष्ठन्ति राजसाः जगन्यगुणवृत्तिस्तः अथो गच्छन्ति तामसाः नान्यं गुणेभ्यः कर्तारं यदा दृष्टानुपश्यति गुणेभ्यश्च परं वेत्ति मद्भावं सोऽधिगच्छति गुणानेतानतीत्य त्रीन् देहि देहसमुद्भवान् जन्म मृत्युर्जरा दुःखैः विमुक्तो मृतमश्नुते। हरे कृष्ण। अर्जुन उवाच कैर्लिङ्गैः स्त्रीन् गुणानेतान् अतीतो भवति प्रभो किमाचारः कथं चैतान् त्रीन् गुणानतिवर्तते। श्रीभगवानुवाच
प्रकाशञ्च प्रवृत्तिञ्च मोहमेव च पाण्डव न द्वेष्टि सम्प्रवृत्तानि न निवृत्तानि काङ्क्षति उदासीनवदासीनः गुणैर्यो न विचाल्यते गुणा वर्तन्त इत्येव योऽवतिष्ठति नेङ्गते समदुःखसुखस्वस्थः समलोष्टाश्म काञ्चनः तुल्यप्रिया प्रियो धीरः तुल्यनिन्दात्मसंस्तुतिः मानापमानयोस्तुल्यः तुल्यो मित्रारिपक्षयोः सर्वारम्भपरित्यागी गुणातीतः स उच्यते। हरे कृष्ण। माञ्चयो व्यभिचारेण भक्तियोगेन सेवते सगुणान् समतीत्यैतान् ब्रह्मभूयाय कल्पते ब्रह्मणो हि प्रतिष्ठाहम् अमृतस्याव्ययस्य च शाश्वतस्य च धर्मस्य सुखसैकान्तिकस्य च ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे गुणत्रयविभागयोगो नाम चतुर्दशोऽध्यायः। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। हरे कृष्णा श्री कृष्णार्पणमस्तु। हरे कृष्णा आज एक अध्याय पारायण करूक अवकाश दिलेलेक भागवत पुराण कोंकणीक मस्त मस्त धन्यवाद सांगतांचे आम्ही आणि आजी पारायण केलं सकळा माताजी काय आणि रतनाक स्पेशल जेवण मस्त मस्त धन्यवाद। हरे कृष्णा ओवर टू यू माताजी। कृष्ण राजेश्वरी माताजी मस्त मस्त धन्यवाद। लास्ट मिनिट तुमका आम्ही एक चॅप्टर दिलेलं आहे तुम्ही कुठले हा म्हणलाय मस्त मस्त धन्यवाद माताजी। कृष्ण सोहणा कोणा कशी पण तुमका हाडयता मस्त मस्त धन्यवाद माताजी। असं केन्ना अशी एक सेवा मेळची तशी जेव। हरे कृष्ण। हरे कृष्ण माताजी मस्त मस्त धन्यवाद। भारी चंद कोण सकळाने मिळालं तुमच्या टीमाना धन्यवाद माताजी। हरे कृष्ण। आता 15 अध्याय पुरुषोत्तम योग म्हणच्या येतासची डॉक्टर सीवी कामत प्रभुजी आणि तांगेल टीम ओवर टू यू प्रभुजी। हरे कृष्ण। हरे कृष्ण। आता मी 15 चॅप्टर म्हणता आसाची 1 to 3 कीनिमा म्हणता आसा 4 to 6 कीनिमाई 7 to 9 आशक्का 10 to 12 अंजलि कामत 13 to 15 रामनाथ राव 16 to 18 सुबमाई म्हणता आसा 19 to 20 पुष्प पै माताजी म्हणता आसाची ओवर टू रामनाथ कीनिमा। हरे कृष्ण। श्री कृष्ण परमात्मने नमः। पुरुषोत्तम योगो नाम अथ पंचदशोऽध्यायः। श्री भगवानुवाच ऊर्ध्वमूलमधश्चाखम् अश्वत्थं प्राहुरव्ययम् शृङ्गांसि यच्च पर्णानि यत्तं वेद स वेदवित् अतश्चोद्भक्तपृष्ठस्य शाखाः गुणप्रवृद्धा विषया प्रवालाः अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्येह तथोपलभ्यते नान्तो न जातिर्न च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन चित्वा। हरे कृष्ण। हरे कृष्णा। ततः पदं तत्पदिमार्जितव्यम् यस्मिन् सन्ति भूयः त्वमेव साध्यं पुरुषं प्रपद्ये यतः निर्माणो
तत्पातयति सूर्यो न तत्सन्तो न पावकः यद्यद्धानविरुद्धन्ते तद्धाम परमं मम। हरे कृष्णा। मम एवांशो जीवलोके जीवभूतः सनातनः मनःषष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यदवाप्नोति यच्चाप्युत्क्रामतीश्वरः गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयात् श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते। हरे कृष्णा। उत्क्रामृतं स्थितं व्यापी भुञ्जनां गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यतन्तो योगिनश्चैनं पश्यन्त्यात्मान्यवस्थितं यतन्तो प्रकृतात्मानो नैनं पश्यन्त्यचेतस यदादित्यगतं तेजो जगद्भासयतेऽखिलम् यच्चन्द्रमसि यच्चगौन्नं तत्तेजो विधिमामकम्। हरे कृष्ण। हरे कृष्ण। घामविश्य च भूतानि धारयाम्यहमोजसा पुष्णामि चौषधी सर्वा सोमो भूत्वरसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधं सर्वस्य चाहं हृदि सन्निविष्टो मत्तस्मृतिर्ज्ञानमपोहनं च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृद्वेदविदेव चाहम्। हरे कृष्ण। शुभमय शुभमय रामनाथ म्हणतो आहे. हा सांगतो मग. द्वाविमौ पुरुषौ लोके क्षरश्चाक्षर एव च क्षरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते उत्तमः सांगता हरे कृष्णा पुरुषस्त्वं हरे कृष्णा उत्तमः पुरुषस्त्वन्यः परमात्मेत्युदाहरतः यो लोकत्रयमाविश्य विभर्तव्यय ईश्वरः यस्माक्षरमतीतोऽहम् अक्षरादपि चोत्तमः आत्मोऽस्मि लोके वेदे च प्रतितः पुरुषोत्तमः। हरे कृष्णा। हरे कृष्णा। यो मामेवमसम्मूढो जानाति पुरुषोत्तमम् स सर्वविद् भजति मां सर्वभावेन भारत इति गुह्यतमं शास्त्रमिदमुक्तं मया नघ एतद्बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे पुरुषोत्तमयोगो नाम पञ्चदशोऽध्यायः। ॐ श्रीकृष्णार्पणमस्तु। हरे कृष्णा। हरे कृष्णा. आमगे टीम किनी मामू माई आशा का अंजलि रामनाथ राव शुभमाई पुष्प माता जी का पूरे धन्यवादों. भगवत पुराण टीम को माया माता जी भारती माता जी आणि विद्या माता जी धन्यवाद. तुम्ही छान कोण कोऑर्डिनेट करता जी. देव बरे करो तुमका. गॉड ब्लेस यू. हरे कृष्णा प्रभुजी मस्त मस्त माया
एक ಮಾತಾಜಿ ಅವೇಕ್ ಸಂತ ಕೊನಕ ಹೀಗೆಲ್ಲ ಮಹೇಶಾಲ್ ಬಾಯ್ಲ ಹೀಗೆಲ್ಲ ಅಮ್ಮಕ ಏಕ ಸೌಕಿನ ಅಡ್ಮಿಟ್ केला ಆಸ್ಪತ್ರೆ ಅಂತ तिकेल एक सकड़ा में एक हेल्थ का एक कोरी तम प्रार्थना माया माताजी ऐकल बा वय वय ऐकत माताजी कळली बेका महेश वय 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 आमका गाना ऐकल बाय जननी माताजी तिगेल ना वय वय तिगेल येतो तुम गेला ಅಂತ वय आमका क्लास काढतो बडा वय वय तिगेला अम्माक सौखीन ऍडमिट झाला तशी एक सकाळाने एक विश कोरणे दवा का वगी तिक सौखी जाऊ तशी म्हणून ऍडमिट केलेला ओढेल आणतो नाही जप करायचंय मी लास्ट का मी ते प्रार्थना करूया पहिला काय केला पुरावा या दृष्टी सांगितले आता तो मध्ये तू एक सांगून सोडणार मग तुमका मध्ये लास्ट सगळं एक काम इफ इट इज पॉसिबल आम्ही एक विच नो ते ओगी सौकी जावं म्हणून एक प्रार्थना करचे हरे कृष्ण महामंत्र एक 3 पंच सांगून तशी करूया जय ना मॅ जयत माता ओके ओके थँक्यू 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 डॉक्टर श्री कामत प्रभूजी मस्त मस्त धन्यवाद तुम्ही केदनाय तुमगेले बिझी शेड्यूल आणि चॅप्टर घेऊन कोऑर्डिनेट करताची मस्त मस्त धन्यवाद सगळ्यांनी भारी चंद म्हणस प्रभूजी हरे कृष्ण आता 16 अध्याय मुखारचे देवाच्या दैवासुर संपद विभाग योग पंचायतची राजेश महाले प्रभुजी and तांगेल टीम over to you प्रभुजी हरे कृष्णा हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे आज आमले 16 अध्याय 16 अध्याय दैवासुर संपत्त विभाग योग हे आमका आज पठन करच्याक ये तसा 1 to 8 स्वातीजी and 9 to 16 दीपाजी and 17 to 24 हाव सांगता over to दीपा स्वातीजी हरे कृष्णा अथ षोडशोऽध्यायः दैवासुरसम्पद्विभागयोगः श्रीभगवानुवाच अभयं सत्त्वसंसिद्धिः ज्ञानयोगव्यवस्थितिः दानं दमश्च यज्ञश्च स्वाध्यायस्तप आर्जवम् अहिंसा सत्यमक्रोधः त्यागा शान्तिरपैशुनम् दया भूतेष्वलोलुप्त्वम् मार्धवम् हीरचापलम् तेज क्षमा धृति शौचम् द्रोहो नातिमानिता भवन्ति सम्पदं दैवीम् अभिजातस्य भारत दम्भो दर्पोऽभिमानश्च क्रोधपारुष्यमेव च अज्ञानं चापि जातस्य पार्थ सम्पदमासुरीम् दैवी सम्पद्विमोक्षाय निबद्धायासुरीमता मासु च सम्पदं दैवीम् अभिजातोऽसि पाण्डव दौभूतसर्गो लोकेऽस्मिन् दैव आसुर एव च दैवो विस्तरस्य प्रोक्तः आसुरं पार्थ मे शृणु प्रवृत्तिं च निवृत्तिं च जनान विदुरासुराः न शौचं नापि चाचारः न सत्यं तेषु विद्यते असत्यमप्रतिष्ठं ते जगदाहुरनीश्वरम् अपरस्वरं सम्भूतं किमन्यत् कामहेतुकम् हरे कृष्ण हरे कृष्ण एतां दृष्टिमवृष्टभ्य नष्टात्मानो लब्धबुद्धयः प्रभवन्त्युग्रकर्माणः क्षयाय जगतो हिताः काममानमदान्विताः
आश्रित्य दुष्पूरम् दम्भमानमदान्विताः मोहाद् गृहीत्वा सद्ग्रहान् प्रवर्तन्ते शुचिव्रताः चिन्तामपरिमेयां च प्रलयान्तामुपाश्रिताः कामोपभोगपरमाः एतावदिति निश्चिताः आशाशतैर्बद्धाः कामक्रोधपरायणाः इहन्ते कामभोगार्थम् अन्यायेनार्थसञ्चयान् इदमद्य मया लब्धम् इमं प्राप्से मनोरथम् इदमस्तीदमपि मे भविष्यति पुनर्धनम् असौ मया हतः शत्रुः हनिष्ये चापरानपि ईश्वरोऽहमहं भोगी सिद्धोऽहं बलवान् सुखी आढ्योऽभिजनवानस्मि कोऽन्योऽस्ति सदृशो मया यक्षे दास्यामि मोदिष्ये इत्यज्ञानविमोहिताः अनेकचित्तविभ्रान्ताः मोहजालसमावृताः प्रसक्ता कामभोगेषु पतन्ति नरकेषु च। हरे कृष्ण। आत्मसंभविता स्तब्धाः मदान्विताः यजन्ते यनामयज्ञस्ते दम्भेनाविधिपूर्वकम् अहङ्कारं बलं दर्पं कामं क्रोधं च संश्रिताः मामात्मपरदेहेषु प्रद्विषन्तोऽभ्यसूयकाः तानहं दिशत क्रूरान् संसारेषु नरदमान् क्षिपाम्य च समशुभान् आसुरेष्वेष योनिषु आसुरीं योनिमापन्नाः मूढा जन्मनि जन्मनि मामप्राप्यैव कौन्तेय ततो यान्त्यधमां गतिम् त्रिविधं नरकस्येदं द्वारं नाशनमात्मनः काम क्रोधस्तथा लोभः तस्मादेतत्त्रयं त्यजेत् एतैर्विमुक्त कौन्तेय तमोद्वारे स्त्रीभिर्नरः आचरत्यात्मन श्रेयः ततो याति परां गतिम् यः शास्त्रविधिमुत्सृज्य वर्तते कामकारतः न स सिद्धिमवाप्नोति न सुखं न परां गतिम् तस्माच्चास्त्रं प्रमाणं ते कार्याकार्यव्यवस्थितो ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुमिहार्हसे। ओम तत्सत् इति मद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे दैवासुर सम्पद्विभागयोगो नाम षोडशोऽध्यायः। हरे कृष्ण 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 हरे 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 राम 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 हरे हरे। हरे कृष्ण। ऐसे आमगे दैवासुर संपद भाग योग पठन करचाक आज दीपाजी स्वातीजी बाळ चंदकन चांकन सांगलात आमके एक अवकाश दिल्ल असा हे अवकाशा बतर धन्यवाद उट्ट माताजी का हांव करत असा। आईचे ही पारायणा बतर पठना बतर आम कोंकणी भागवत ग्रुपान एक अवकाश दिला का अनंत अनंत धन्यवाद करता। हरे कृष्ण हरे कृष्ण। कृष्णा मस्त मस्त धन्यवाद प्रभूजी। तुम्ही अशीच बिझी असताची जाल्यार तुमगेले
अशी टाइम देऊन तुम्ही येताची सगळे चॅप्टर कोऑर्डिनेट करताची मस्त मस्त धन्यवाद प्रभूजी अशी तुम्ही सेवा देऊ का म्हणून रिक्वेस्ट करता अनंत अनंत धन्यवाद. हरे कृष्ण. आता मुखारचे 17th चॅप्टर 17 चॅप्टर श्रद्धात्रय विभाग योग पुढच्या इतिहासाची 1 to 7 दिव्या कामत माताजी, 8 to 14 प्रमिळा भट माताजी, 15 to 21 विजया भट माताजी, तशीच 22 to 28 आशा नायक माताजी. ओव्हर टू यू दिव्या कामत माताजी. हरे कृष्ण. हरे कृष्ण माताजी. अतः सप्तदशोऽध्यायः श्रद्धात्रय विभाग योगः. अर्जुन उवाच ते शस्त्रविधिमुत्सृज्य यजन्ते श्रद्धयान्वितः तेषां निष्ठतु खा कृष्णा सत्त्वमाहो रजस्तमा. श्रीभगवानुवाच त्रिविधा भवति श्रद्धः देहिनां सा स्वभावजा सात्विकी राजसी चैव तामसी चेति तां शृणु. सत्त्वानुरूप सर्वस्य श्रद्धा भवति भारत. श्रद्धामयोऽयं पुरुषो यो यच्छ्रद्ध स एव सः. यजन्ते सात्विका देवन् यक्षरक्षांसि राजसः. प्रेतान् भूतगणांश्चन्ये यजन्ते तामसा जनः. अशस्त्रविहितं घोरं तप्यन्ते एतपोजनः. दम्भ अहङ्कार संयुक्तः कामरागाबलान्वितः कर्षयन्ता शरीरस्थं भूताग्राममचेतसः. मां चैवन्तः शरीरस्थं तान् विद्यसुरनिश्चयन्. आहारस्त्वपि सर्वस्य त्रिविधो भवति प्रियः. यज्ञस्तपस्तथा दानं तेषां भेदामिमं शृणु. हरे कृष्ण माताजी. धन्यवाद. हरे कृष्ण. आयुस्तत्त्वबलारोग्य सुखप्रीतिविवर्धनाः रस्या स्निग्धा स्थिरा हृद्या आहारस्तात्विकप्रियाः तत्त्वं ललवणात्युष्ण तीक्ष्णरूक्षविदाहिनः आहारराजसस्येष्टा दुःखशोकामयप्रदाः यातयामङ्गतरसं पूतिपर्युषितं च यत् उच्छिष्टमपि कामेध्यं भोजनं तामसप्रियम् अपलाकाङ्क्षिभिर्यज्ञो विधिदृष्टो य युज्यते यष्टव्यमेवेति मनः समाधाय स सात्विकः अभिसन्धाय तु फलं दम्भासमपि चैव यत् युज्यते भरतश्रेष्ठ संयज्ञं विद्धि राजसं. विधिहीनमृष्टानं मन्त्रहीनमदक्षिणं श्रद्धाविरहितं यज्ञं तामसं परिचक्षते. देवद्विजगुरुप्राज्ञा पूजनं शौचमार्जवं ब्रह्मचर्यमहिंसा च शारीरं तप उच्यते. हरे कृष्ण. हरे कृष्ण. विजय भट माताजी. ಮಾಯಕತನ ಜಾಯಿನ್ ಜಲ್ಲಿಂಚಿ ಜಾಯಿನ್ ಜನರಲ್ ಫ್ರೀ ಇಲ್ಲ ವಯಸ್ಸತ್ತಾನೆ ವೈ ವಿಜಯ ಭಟ್ ಮಾತಾಜಿ. हरे कृष्ण. तुम्ही कंटिन्यू करा माताजी. तर नाही रापायात प्रमिला भट माताजी. अनुदैवकरो वाक्यं सत्यं प्रियहितं च यत् स्वाध्यायाभ्यसनं चैव वाङ्मयं तप उच्यते. मनःप्रसाद सौम्यत्वं मौनमात्मविनिग्रहः भावसंशुद्धिरित्येतत् तपोमानसमुच्यते. श्रद्धया परया तप्तन् तपस्तत्त्रिविधं नरैः अफलाकाङ्क्षिभिर्युक्तैः सात्विकं परिचक्षते. सत्कारमानपूजार्थं तपोदम्भेन चैव यत्
क्रियते तदिह प्रोक्तं राजसञ्चरमध्रुवम् मूढग्राहेणात्मनो यत् पीडया क्रियते तपः परस्योत्सादनार्थं वा तत्तामसमुदाहृतं दातव्यमिति यद्दानं दीयतेनुपकारिणे देशे काले च पात्रे च तद्दानं सात्विकं स्मृतं यत्तु प्रत्युपकारार्थं फलमुद्दिश्य वा पुनः दीयते च परिक्लिष्टं तद्दानं राजसं स्मृतम्। हरे कृष्ण। हरे कृष्ण। अदेशकाले यद्दानम् अपात्रेभ्यश्च दीयते असत्कृतमवज्ञातं तत्तामसमुदाहृतम्। ॐ तत्सदिति निर्देशः ब्रह्मणस्त्रिविधः स्मृतः ब्राह्मणास्तेन वेदाश्च यज्ञाश्च विहिताः पुरा तस्मादोमित्युदाहृत्य यज्ञदानतपः क्रियाः प्रवर्तन्ते विधानोक्ताः सततं ब्रह्मवादिनां तदित्यनभिसन्धाय फलं यज्ञतपः क्रियाः दानक्रियाश्च विविधाः क्रियन्ते मोक्षकाङ्क्षिभिः सद्भावे साधुभावे च सदित्येतत् प्रयुज्यते प्रशस्ते कर्मणि तथा सच्चब्दः पार्थयुज्यते यज्ञे तपसि दाने च स्थिति सदिति चोच्यते कर्म चैव तदर्थीयं सदित्येवाभिधीयते अश्रद्धया हुतं दत्तं तपस्तप्तं कृतं च यत् असदित्युच्यते पार्थ न च तत्प्रेत्य नो इह। ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे श्रद्धात्रयविभागयोगो नाम सप्तदशोऽध्यायः। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। हरे कृष्ण। हरे कृष्णा। प्रणे भारीचंद कोंडमंडल सहाजी, दिव्या कामत माताजी, प्रमिळा भट माताजी, विजया भट माताजी आणि आशा नायक माताजी सगळ्यांनी भारीचंद कोंडमंडल सर अशी तुम्ही येऊन केदनाय साव देवका माताजी मस्त मस्त धन्यवाद। हरे कृष्ण। आता कडेचे नेक्स्ट अध्यायाच्या कडेचे अध्याय मोक्ष संन्यास योग ಮುಂಚೆ ಇದ್ದಸಜಿ 1 to 6 शांति शानभोग माताजी, 7 to 12 मंगलापय माताजी, 13 to 18 कलावती अवधानी माताजी, 19 to 24 भव्यापय माताजी, 25 to 30 दीपा भट माताजी, 31 to 36 गीता नायक माताजी, 37 to 42 स्फूर्तिपय माताजी, 43 to 48 सुमिता भट माताजी, 49 to 54 आरती प्रभु माताजी, 55 to 60 सुपर्णा भट माताजी, 61 to 66 संध्या ईश्वर माताजी, 67 to 72 शिशिर शानबाग, 73 to 78 प्रत्युषा गिनी। ओवर टू यू शांति शानबाग माताजी। हरे कृष्णा। हरे कृष्ण। ओम श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथाष्टदशोऽध्यायः मोक्षसंन्यासयोगः। अर्जुन उवाच सन्न्यासस्य महाबाहो तत्त्वमिच्छामि वेदितुम् त्यागस्य च ऋषिकेश पृथक् केशिनिषूदन। श्रीभगवानुवाच काम्यानां कर्मणान्यासं सन्न्यासं कवयो विदुः सर्वकर्मफलत्यागं प्राहुस्त्यागं विचक्षणाः। त्याज्यं दोषवदित्येके कर्म प्राहुर्मनीषिणः यज्ञदानतपः कर्म न त्याज्यमिति चापरे। निश्चयं शृणु मे तत्र त्यागे भरतसत्तम। त्यागो हि पुरुषव्याघ्र त्रिविधः सम्प्रकीर्तितः यज्ञदानतपः कर्म न
त्याजं कार्यमेव तत् यज्ञोदानं तपश्चैव पावनानि मनीषिणाम् एतान्यपि तु कर्माणि सङ्गं त्यक्त्वा फलानि च कर्तव्यानीति मे पार्थ निश्चितं मतमुत्तमम्। हरे कृष्ण। हरे कृष्ण। नियतस्य तु सन्न्यासः कर्मणो नोपपद्यते मोहातस्य परित्याग तामस परिकीर्तितः दुःखमित्येव यत्कर्म कायक्लेशभयात् त्यजेत् स कृत्वा राजसं त्यागं नैव त्यागफलं लभेत् कार्यमित्येव यत्कर्म नियतं क्रियतेऽर्जुनः सङ्गं त्यक्त्वा फलं चैव तत्यागः सात्विको मतः न द्वेष्ट कुशलं कर्म कुशलेनानुषज्यते त्यागी सत्त्वसमाविष्टः मेधावी छिन्न संशयः न हि देहभृता शक्यं त्यक्तुं कर्माण्यशेषतः यस्तु कर्मफलत्यागी तत्यागीत्यभिधीयते अनिष्टमिष्टं मिश्रं च त्रिविधं कर्मणः फलं भवत्यत्यागिनां प्रेत्य न तु सन्न्यासिनां क्वचित्। हरे कृष्णा। हरे कृष्ण। पञ्चेतानि महाबाहो कारणानि निबोध मे सांख्ये कृतान्ति प्रोक्तानि सिद्धये सर्वकर्मणाम् अधिष्ठानं तथा कर्ता करणं च पृथग्विधं विविधाश्च पृथक्केष्ठाश्च दैवं चैवात्र पञ्चमम् शरीरवाङ्मनोभिर्यत् कर्म प्रारभते नरः न्यायं वा विपरीतं वा पञ्चेति तस्य हेतवः तत्रैवं सति कर्तारम् आत्मानं केवलं तु यः पश्यत् कृतबुद्धित्वात् न स पश्यति दुर्मतिः यस्य नाहङ्कृतो भावो बुद्धिर्यस्य वक्लिप्यते हत्वापि न इमां लोकान् न हन्ति न निबध्यति ज्ञानं ज्ञेयं परिज्ञाता त्रिविधा कर्म चोदन करणं कर्म कर्तेति त्रिविध कर्म संग्रहः। हरे कृष्ण। हरे कृष्ण। ज्ञानं कर्म च कर्ता च हृदैव गुणभेदतः प्रोच्यते गुणसङ्ख्याने यथा वच्छृणुतान्यपि सर्वभूतेषु येनैकं भावमव्ययमीक्षते अविभक्तं विभक्तेषु तज्ज्ञानं विद्धि सात्विकं पृथक्त्वेन तु यज्ञानं नानाभावान् पृथग्विधान् वेत्ति सर्वेषु भूतेषु तज्ज्ञानं विद्धि राजसं यत्तु प्रश्नवदेकस्मिन् पारे सक्तमहैतुकम् अतत्वार्थवदल्पं च तत्तामसमुदाहृतं नियतं सङ्गरहितम् अरागद्वेषतः कृतम् अफलप्रेप्सुना कर्म यत्ता सात्विकमुच्यते यत्तु कामेप्सुना कर्म साहङ्कारेण वा पुनः क्रियते बहुलायासं तद्राजसमुदाहृतम्। हरे कृष्ण। दीपा भट माता जी ना दिसता And that will also from the तुम्ही कंटिन्यू करता Congress. हाँ जॉईन Now, I just have to say, why does the Congress always want me? हा सांगू का वेळ माताजी खंयच्यान स्टार्ट कर 25 to 30 हा हा सांगतो मी
अनुबन्धं क्षयं हिंसाम् अनपेक्ष्य च पौरुषं मोहादारभ्यते कर्म यत्तत्तामसमुच्यते संगो नहं वादी धृत्युत्साहसमन्वितः सिद्ध्यसिद्ध्योर्निर्विकारः कर्ता सात्विक उच्यते रागी कर्मफलप्रेप्सुः लुब्धो हिंसात्मको शुचिः हर्षशोकान्वितः कर्ता राजस परिकीर्तितः अयुक्त प्राकृतस्तब्धः शठो नैष्कृतिकोलसः विषादी दीर्घसूत्री च कर्ता तामस उच्यते बुद्धिर्भेदं धृतिश्चैव गुणतस्त्रिविधं शृणु प्रोच्यमानमशेषेण पृथक्त्वेन धनञ्जय प्रवृत्तिं च निवृत्तिं च कार्याकार्ये भयाभये बन्धं मोक्षं च या वेत्ति बुद्धि सा पार्थ सात्विकी। हरे कृष्णा। हरे कृष्णा। यया धर्ममधर्मं च कार्यं च कार्यमेव च अयथावत् प्रजानाति बुद्धिः सा पार्थ राजसी। अधर्मं धर्ममिति या मन्यते तमसावृता सर्वार्थानि परितांश्च बुद्धिः सा पार्थ तामसी। धृत्या यया धारयते मनः प्राणेन्द्रियक्रियाः योगेनाव्यभिचारिण्या धृतिः सा पार्थ सात्विकी। यया तु धर्मकामार्थान् धृत्या धारयते अर्जुन प्रसंगेन फलाकांक्षी धृतिः सा पार्थ राजसी। यया स्वप्नं भयं शोकं विषादं मदमेव च न विमुञ्चति दुर्मेधा धृतिः सा पार्थ तामसी। सुखं त्विदानीं त्रिविधं शृणु मे भरतर्षभ अभ्यासाद्रमते यत्र दुःखान्तं च निगच्छति। हरे कृष्णा। यत्तदग्रे विषमिव परिणामे मृतोपमं तत्सुखं सात्विकं प्रोक्तम् आत्मबुद्धिप्रसादजं विषयेन्द्रियसंयोगात् यत्तदग्रे मृतोपमं परिणामे विषमिव तत्सुखं राजसंस्मृतम् यदग्रे चानुबन्धे च सुखं मोहनमात्मनः निद्रालस्य प्रमादोत्थं तत्तामसमुदाहृतम् न तदस्ति पृथिव्यां वा दिवि देवेषु वा पुनः सत्वं प्रकृतिजैर्मुक्तं यथेभिः स्यात् त्रिभिर्गुणैः ब्राह्मण क्षत्रिय विशां शूद्राणां च परन्तप कर्माणि प्रविभक्तानि स्वभावप्रभवैर्गुणैः शमोदमस्तपः शौचं क्षान्तिरार्जवमेव च ज्ञानं विज्ञानमास्तिक्यं ब्रह्म कर्म स्वभावजम्। हरे कृष्णा। शौर्यं तेजो धृतिर्दाक्षिण्ये युद्धे चाप्यपलायनम् दानमीश्वर भावश्च क्षात्रं कर्म स्वभावजम् कृषि गौरक्ष्य वाणिज्यं वैश्यकर्म स्वभावजम् परिचर्यात्मकं कर्म शूद्रस्यापि स्वभावजम् स्वे स्वे कर्मण्यभिरतः संसिद्धिं लभते नरः स्वकर्म निरतः सिद्धि यथा विन्दति तच्छृणु
यतः प्रवृत्तिर्भूतानां येन सर्वमिदं ततं स्वकर्मणा तमभ्यर्च्य सिद्धिं विन्दति मानवः श्रेयान् स्वधर्मो विगुणः परधर्मात् स्वनुष्ठितात् स्वभावनियतं कर्म कुर्वन्नाप्नोति किल्बिषम् सहजं कर्म कौन्तेय सदोषमपि न त्यजेत् सर्वारम्भा हि दोषेण धूमेनाग्निविवावृताः। हरे कृष्ण। हरे कृष्ण। असक्तबुद्धिः सर्वत्र जितात्मा विगतस्पृहः नैष्कर्म्यसिद्धिं परमां सन्न्यासेनाधिगच्छति। सिद्धिं प्राप्तो यथा ब्रह्मा तथाप्नोति निबोध मे। समासेनैव कौन्तेय निष्ठा ज्ञानस्य या परा। बुद्ध्या विशुद्धया युक्तो धृत्यात्मानं नियम्य च शब्दादीन् विषयान् त्यक्त्वा रागद्वेषौ व्युदस्य च विविक्तसेवी लघ्वाशी यतवाक्कायमानसः ध्यानयोगपरो नित्यं वैराग्यं समुपाश्रितः। अहङ्कारं बलं दर्पं कामं क्रोधं परिग्रहं विमुच्य निर्ममः शान्तो ब्रह्मभूयाय कल्पते। ब्रह्मभूतः प्रसन्नात्मा न शोचति न काङ्क्षति समः सर्वेषु भूतेषु मद्भक्तिं लभते पराम्। हरे कृष्ण। हरे कृष्ण। भक्त्या मामभिजानाति यावान्यश्चास्मि तत्त्वतः ततो मां तत्त्वतो ज्ञात्वा विशते तदनन्तरम् सर्वकर्माण्यपि सदा कुर्वाणो मद्व्यपाश्रयः मत्प्रसादादवाप्नोति शाश्वतं पदमव्ययम्। चेतसा सर्वकर्माणि मयि सन्न्यस्य मत्परः बुद्धियोगमुपाश्रित्य मच्चित्तः सततं भव। मच्चित्तः सर्वदुर्गाणि मत्प्रसादात् तरिष्यसि। अथ चेत्त्वमहङ्कारान् न श्रोष्यसि विनङ्क्ष्यसि। यदहङ्कारमाश्रित्य न योत्स्य इति मन्यसे। मिथ्यैष व्यवसायस्ते प्रकृतिस्त्वां नियोक्ष्यति। स्वभावजेन कौन्तेय निबद्धस्वेन कर्मणा कर्तुं नेच्छसि यन्मोहात् करिष्यस्य वशोऽपि तत्। हरे कृष्ण। हरे कृष्ण। ईश्वरः सर्वभूतानां हृद्देशेऽर्जुन तिष्ठति भ्रामयन् सर्वभूतानि यन्त्रारूढानि मायया तमेव शरणं गच्छ सर्वभावेन भारत तत्प्रसादात् परां शान्तिं स्थानं प्राप्स्यसि शाश्वतम् इति ते ज्ञानमाख्यातं गुह्यात् गुह्यतरं मया विमृश्यैतदशेषेण यथेच्छसि तथा कुरु सर्वगुह्यतमं भूयः शृणु मे परमं वचः इष्टोऽसि मे दृढमिति ततो वक्ष्यामि ते हितं मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु मामे वैश्यसि सत्यं ते प्रतिजाने प्रियोऽसि मे सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः। हरे कृष्णा।
हरे कृष्ण इदं ते न तपस्काय न भक्ताय कदाचन न च शुश्रूषवे वाच्यं न च माम्योऽभ्यसूयति य इमं परमं गुह्यं मद्भक्तेष्वभिधास्यति भक्तिं मयि परां कृत्वा मामे वैष्यत्य संशयः न च तस्मान्मनुष्येषु कश्चिन्मे प्रियकृत्तमः भविता न च मे तस्मात् अन्यः प्रियतरो भुवि अध्येष्यते च य इमं धर्म्यं संवादमावयोः ज्ञानयज्ञेन तेनाहम् इष्टस्यामिति मे मतिः श्रद्धावाननसूयश्च शृणुयादपि यो नरः सोऽपि मुक्तः शुभाल्लोकान् प्राप्नुयां पुण्यकर्मणाम् कच्चिदेतच्छ्रुतं पार्थ त्वयैकाग्रेण चेतसा कच्चिदज्ञानसम्मोहः प्रणष्टस्ते धनञ्जय हरे कृष्ण हरे कृष्ण अर्जुन उवाच नष्टो मोहस्मृतिर्लब्धा त्वत्प्रसादान्मयाच्युत स्थितोऽस्मि गतसन्देहः करिष्ये वचनं तव सञ्जय उवाच इत्यहं वासुदेवस्य पार्थस्य च महात्मनः संवादमिमम श्रौषम् अद्भुतं रोमहर्षणम् व्यासप्रसादात् श्रुतवान् एतद्गुह्यमहं परम् योगं योगेश्वरात् कृष्णात् साक्षात् कथयत स्वयं राजन् संस्मृत्य संस्मृत्य संवादमिममद्भुतम् केशवार्जुनयोः पुण्यं हृष्यामि च मुहुर्मुहुः तच्च संस्मृत्य संस्मृत्य रूपमत्यद्भुतं हरेः विस्मयो मे महान् राजन् हृष्यामि च पुनः पुनः यत्र योगेश्वरः कृष्णः यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिः ध्रुवानीतिर्मतिर्मम ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे मोक्षसन्न्यासयोगो नाम अष्टादशोऽध्यायः श्रीकृष्णार्पणमस्तु हरे कृष्ण हरे कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण हरे कृष्ण मस्त मस्त ಧನ್ಯವಾದ ಪ್ರತ್ಯುಷ ಶಿಶಿರ ಚೆರಡು ಸುರ್ವೆ ಧನ್ಯವಾದಿತ್ತ त्यामुळे ताने तांगेल टाइम काढून तांगेले एज अरेत्ताती मस्त मस्त धन्यवाद चिरडवानो तुम्ही शेकेदना येऊन म्हणू आमकां पुरा प्रोत्साहन दिवका म्हणून हांव रिक्वेस्ट करता मस्त मस्त धन्यवाद देव तुमकां बरें कर म्हणून हांव प्रार्थना करता तशीच शांती शानबाग माताजी चुक्कन तिलेताची मस्त मस्त धन्यवाद माताजी केदना येवका अशीची मंगला पे माताजी कलावती अवधानी माताजी भव्या पै माताजी गीता नायक माताजी स्फूर्ति पै माताजी सुमिता भट माताजी आरती प्रभा माताजी सुपर्णा भट माताजी संध्या ईश्वर माताजी सगळ्यां काही मस्त मस्त धन्यवाद तुम्ही केदनाय येवन रिसेट करताची अनंत अनंत धन्यवाद मस्त मस्त तुमकां धन्यवाद सांगता अशी तुम्ही केदनाय सेवा दिवका म्हणून रिक्वेस्ट करता मस्त मस्त आयका संध्याईश्वर माताजी आणि कलावती माता जेवतानी कलावती माता जेवतानी आय थिंक US आसा संध्याईश्वर माताजी खंयची भायर आसा खंय म्हणगोत ना म्हाका संध्याईश्वर माताजी आसा लंडन आसा अच्छा लंडन आसा पयर 12 तारीख येयली वय
हरे कृष्ण पुरा इंटरनॅशनल आमगेले भारीच्यान जावन चलता खंय आसूं आमगेले रिसायटीस खंय तो कोण जाल्यार म्हणटाची इवन थोडे माताजी ट्रॅव्हलिंग करताना म्हणटा ते हांव पळयलां मस्त मस्त खुशी जाता की अशीच आमगेले कृष्ण आमकां अशीच आमकां सपोर्ट करो म्हणून म्हाका डाऊट आशिल्लें संध्या ईश्वर माताजी जॉइन जाताच की ना म्हणून मागीर पक्कन येता हा चलो जॉइन जालीची तू फोन करच पुढे फोन चालल्या म्हणून फोन करतो ना. हरे कृष्ण हरे कृष्ण. कलावती उदानी माताजी मस्त धन्यवाद. मस्त धन्यवाद सगळ्यांक. आयचे भगवद्गीता पारायण हांगा संपन्न जाता. आमगेले सखीचरण माताजी सगळ्यांक आयकूतस मुरलीधर प्रभू आणि सखीचरण माताजी आणि फाउंडर मेंबर्स आमगेले सखीचरण माताजीले आम्माक राईट हिप रिप्लेसमेंट सर्जरी जालेली आसा. आम्ही सगळ्यांनी तिगेले ते बघीत आनी हरे कृष्ण रिकवर तातूंत भायर येवका. जय शर्मा माताजी सगळ्यांक गोतूच तांणी येता ते आमगेले रिसेट करूंक. आमी सगळ्यांनी तांगेले आरोग्या खातीर तांणी उपास सौख्य जावन वडकी येवका म्हणून आमी कृष्णा लागीं प्रार्थना करूं. हरे कृष्ण महामंत्र 3 पाटी म्हणया. सगळ्यांनी अनम्यूट कर म्हण हांव रिक्वेस्ट करता. हरे कृष्णा हरे कृष्णा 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 हरे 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 राम राम हरे राम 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 हरे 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 कृष्णा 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 हरे कृष्णा हरे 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 राम हरे राम राम हरे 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 कृष्णा हरे कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्ण. मस्त मस्त धन्यवाद. सगळ्यांनी प्रार्थना केल्या रे कृष्ण वग्गे ऐकत काही सगळे आमगे वैष्णव भक्त अंतू मस्त मस्त सगळ्यांक धन्यवाद. थोडे अनाउन्समेंट मध्ये आम्ही करनाशिल्ला वगे वगे सांगता मस्त वेळ जालेलो आसा. भगवत प्रवाह सिरीज जात सगळ्यांक आयकतोस सोमारा बुधवारा शुक्रारा पर सोमारा 26 8:30 टॉपिक आसा ए मॅग्निफिसेंट गॅदरिंग ऑफ मेनी ग्रेट साउल्स. स्पीकर आसाची हर ग्रेस डॉक्टर नळिनी रुक्मिणी माताजी भारी लायक स्पीकर आसा कोणी चुकोवचे ना म्हणून हांव रिक्वेस्ट करता. तशीच शनिवाराचे प्रभुपाद लिलामृत चलत आसा 7:30 सगळ्यांनी जॉईन करता. आयताराचे सकाळी जपा सेशन आसा 5:30 सकाळी. ताका कोणाक 10 ऑफेन्स जो महामंत्र लीड करचो असल्यार तुम्ही शिल्पा माताजीक श्रीमती शिल्पा हेगडे माताजीक नाव दिवेत. तशीच नेक्स्ट एकादशी पांडव निर्जला एकादशी होड एकादशी अशीच भगवद्गीता पारायण असता. तुम कोणाक पार्टिसिपेट करचो आसा तांणी 1 to 6 मार्क दिवेत. जो 7 to 12 हरग्रेस विनोदवाणी माताजी विद्या माताजीक दिवेत. तशीच 13 to 18 श्रीमती भारती पै माताजी हांकां दिवेत. सकळ सेशन आपण फुडें हरे कृष्ण महामंत्र म्हणचे आसता. खंयचे रागार म्हण येता 5 मिनिट तुमकां कोणाक म्हणचे आसा तांकां तांणी हरग्रेसचे जयगौरांगी माताजी आमगे जयंती नायक माताजी हांकां नाव दिवपाक रिक्वेस्ट करता. तशीची मॅरेज ब्युरो स्टार्ट केलेलो आसा. ताजे कोणाक डिटेल्स जाय व्रजगोपी माताजी हरग्रेस व्रजगोपी माताजी देव हरग्रेस राधिका भाव माताजी हांकां तुमी निमगोवेत. तशीच नेक्स्ट वैष्णव भजन संध्या 29 मे आसा थर्सडे 8:30 आसा. थीम आसा न्यू कीर्तन सर. कोणाक हाजे डिटेल्स जावकात आनी राजेश्वरी राव माताजी देव श्रीमती रश्मी भट माताजी देव गायत्री कामत माताजी हांकां कॉन्टॅक्ट करीत. हांगा आमगेले आयचे कार्यक्रम आमी समाप्त करूया. एंड करतना विद्या माताजी. हरे कृष्णा. पांचाकल्पतरुभ्यश्च कृपा सिंधुभ्येव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. भारतीबाई माताजी एंड केले. तुमगेले तेगाले अंकर सकाळ केन्ना धन्यवाद केन्नाय तुम्ही कडले फर्स्ट तुकून लास्ट ताय करता आसता ती सकाळाक तुम्ही धन्यवाद दिता ती जाल्यार तुमकां तशें जावना म्हळ्यार तुमी इतले लायकून करता ती की प्रत्येकले तेगे सो नायस. तशें जाल्यार आमी तुमकांय आमगेले हृदयपूर्वक एक धन्यवाद आमगेले सकाळ परवागे. मस्त मस्त धन्यवाद माताजी. तुम्ही मनापासून आमकां आशीर्वाद करतात केन्नाय केन्नाय तुमगेले एक हात आमगेले तेगाले माथ्यार आसा म्हणून हांव रिक्वेस्ट करता. धन्यवाद माताजी. धन्यवाद धन्यवाद.